धन्यवादः। प्रथमतः अत्र मम गुरुजनाः अपि वर्तन्ते, अतः तान् सर्वान् प्रणम्य विषयं प्रस्तोतुम् इच्छामि। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। एवञ्च त्रिषु दिनेषु विशेषेण शब्दविषये चर्चा आसीत्। एवञ्च साधुशब्दविषये चर्चा जाता। शब्दविषयिणी या चर्चा भाष्ये वर्तते, यतः शब्दानुशासनम् इत्येव भाष्यस्य आरम्भः भवति, अथ शब्दानुशासनम् इति। एवञ्च शब्दविषये या चर्चा महाभाष्ये वर्तते, सा च चर्चा अस्माभिः अवलोकिता। एवञ्च अस्मिन् पाठे अद्य विशेषः च किञ्चिदिव अर्थविषये चिन्तयामः। एवञ्च शब्दविचारः कृतः अस्ति, अतः अर्थोऽपि प्रधानः विषयः। एवञ्च अर्थविषये किञ्चिदिव चिन्तनं कुर्मः। विशेषेण वाक्यपदीयम् आश्रित्य विचारः क्रियते, किन्तु तत्र क्रमशः वाक्यपदीयस्य श्लोकान् न पाठयामि। अवगमनार्थं ये अंशाः अपेक्षिताः तानेव अत्र उपस्थापयामि। अतः किञ्चित् प्रसिद्धं कानिचन वाक्यानि स्वीकृत्य अत्र चिन्तयामः। अहं अत्र स्क्रीन् शेर् करिष्यामि। अस्तु, दृश्यते खलु इदानीम्? आम् आचार्य। अत्र कानिचन वाक्यानि मया अग्रे लिखितानि वर्तन्ते। तत्र भवद्भिः उत्तरं देयं, किन्तु उत्तरं अन्म्यूट् कृत्वा न वदन्तु। प्रायः सन्देशार्थं मेसेज् प्रेषयितुम् अवकाशः भवति। एवञ्च तत्र कानिचन वाक्यानि वर्तन्ते। सर्वेषु वाक्येषु अपि नरसिंह इति पदमस्ति। पञ्चवाक्यानि प्रायः वर्तन्ते, सर्वेषु वाक्येषु अपि नरसिंह इति पदमस्ति। किन्तु कस्मिन् वाक्ये नरसिंह इति पदं विष्णोः अवतारं सूचयति इति उत्तरं देयम्। एवञ्च उत्तरं तु तत्र संख्यारूपेणेव उत्तरं दातुं शक्नुवन्ति। 1 2 3 इति टैप् कुर्वन्ति चेत् अलम्। अतः अन्म्यूट् न कुर्वन्तु, केवलं तत्र मेसेज् सन्देश उट्टङ्कनार्थं अवकाशः भवति, तत्र उत्तरं प्रयच्छन्तु। अहं वाक्यानि आदौ दर्शयिष्यामि। नरसिंहः स्तम्भं विदार्य प्रत्यक्षी भवति। नरसिंहः स्तम्भं विदार्य प्रत्यक्षी भवति। एवञ्च किं करणीयं, तत्र अत्र विद्यमानं पदं विष्णोः अवतारभूतं नरसिंहं सूचयति उत न इत्येवम् उत्तरं देयम्। आदौ वाक्यानि दर्शयिष्यामि, ततः परमेव उत्तरं वदन्तु। नरसिंहस्य पिता उमेशः, द्वितीयं वाक्यं। तृतीयं, नरसिंहरावं श्रुत्वा हिरण्यकशिपुः भीतः। चतुर्थं, नरसिंहरावः भारतस्य प्रधानमन्त्री आसीत्। पञ्चमं, नरसिंहः हिरण्याक्षस्य निहता। इदानीम् उत्तरं वक्तुं शक्नुवन्ति। प्रश्नं न पृच्छन्तु, केवलम् उत्तरविषये एव। निमिषद्वयं स्वीकुर्वन्तु, चिन्ता नास्ति। एवञ्च बहुभिः उत्तरं लिखितं। कैश्चित् प्रथमवाक्ये
इति उत्तरं दत्तमस्ति, कैश्चित् प्रथमे तृतीये इति उत्तरं दत्तं, कैश्चित् प्रथमे तृतीये पञ्चमे इति उक्तं, पञ्चमे केवलम् इत्यपि उत्तरमस्ति। एवञ्च प्रथमे श्लोके प्रथमवाक्ये वाक्यविषये तु कस्यापि सन्देहः नास्ति, प्रायः सर्वेपि प्रथमवाक्यं तु लिखितवन्तः। एवञ्च अस्तु, प्रश्नः कः इदानीं, कथम् अस्य अर्थः इदानीं भवद्भिः उत्तरं दत्तं, किं समीचीनं किम् असमीचीनम् अनन्तरं चिन्तयामः, किन्तु यदा मया प्रश्नः पृष्टः तदा भवद्भिः अन्तिमवाक्ये दोषः अस्ति इत्यपि केचन चिन्तयन्ति, तद्विषये चर्चां करिष्यामि। एवञ्च यदा मया प्रश्नः पृष्टः इदानीं भवन्तः उत्तरं दातुम्, अर्थात् अस्मिन् वाक्ये नरसिंहपदस्य अयमर्थः इति निर्णेतुं शक्नुवन्ति। प्रथमवाक्ये नरसिंहपदस्य अयमर्थः, द्वितीयवाक्ये अयमर्थो न, तृतीयवाक्ये अयमर्थः, अथवा पञ्चमवाक्ये कोऽपि दोषः वर्तते इति अस्माभिः निर्णयः कृतः। एवञ्च कथं ज्ञातं, यतः सर्वेषु वाक्येषु अपि नरसिंहः इत्येव पदमस्ति। इदानीं वाक्यद्वये नरसिंहराव इति पदं वाक्यद्वये अस्ति, तथापि अस्माभिः तत्र तृतीयवाक्यं चितं, चतुर्थं वाक्यं केनापि न चितम्। एवञ्च अत्र विद्यमानपदस्य कः अर्थः इति निर्णेतुं कोऽपि क्रमः अस्ति अस्माकं मनसि, तदाश्रित्य अस्माभिः निर्णयः क्रियमाणः अस्ति। अत्र नरसिंहपदस्य विष्णोः अवतारः इत्यर्थः, अत्र विष्णोः अवतारः इत्यर्थो न, एवञ्च अत्र इदं वाक्यम् अशुद्धमस्ति इति अस्माभिः निर्णयः क्रियमाणः वर्तते। एवञ्च अर्थस्य निर्णयः कथं भवति, यद्यपि सर्वेषु वाक्येषु नरसिंहपदमस्ति, तथापि वयम् एतेषु वाक्येषु समीचीनतया अर्थं निर्णेतुं समर्थाः स्मः। एवञ्च पदं समानं चेदपि, अथवा व्युत्पत्त्या व्याकरणव्युत्पत्तिं यदि पश्यन्ति, प्रायः सर्वेषु वाक्ये सर्वत्रापि नरसिंहपदस्य व्युत्पत्तिः समानरीत्या एव उच्येत, तथापि अर्थे कश्चन भेदः अस्ति इति सर्वैरपि निश्चितम्। एवञ्च अयम् अर्थभेदः अथवा अर्थः कथं निर्णीयते, अन्यदेकम् उदाहरणं स्वीकरिष्यामि, ततः परं पुनः आगमिष्यामि, अत्र एतेषां वाक्यानां विषये पुनः चर्चां करिष्यामः। अयं कश्चन प्रसिद्धः श्लोकः, वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति। अत्र पितरौ इति पदमस्ति, कः अर्थः इति यदि चिन्तयामः, अत्र द्वित्राः प्रश्नाः भवितुमर्हन्ति। प्रथमतः विग्रहवाक्यं कथं, पितरौ इति द्विवचनं तु दृश्यते, अतः विग्रहवाक्यं कथम् इति प्रश्नो भवति। तत्र द्विधा विग्रहवाक्यं वक्तुं शक्येत। कश्चन वदेत् पिता च पितरौ, यथा रामश्च रामश्च रामौ एकशेषः, एवं पिता च पितरौ। एकं पिता च पितरौ पार्वती परमेश्वरौ इति खलु अस्ति, तस्य विशेषणं खलु इति चेत् न, तत्र पार्वतीपः च रमेश्वरश्च पार्वती परमेश्वरौ इति कश्चन विग्रहवाक्यं प्रदर्शयेत्। पार्वतीपः शिवः, रमायाः ईश्वरः विष्णुः, द्वौ स्तः, अतः पितरौ इति द्विवचनम् इति कश्चन अर्थं वदेत्। अन्यः कश्चन वदेत् न, माता च पितरौ, एकशेषः, किन्तु माता च पितरौ इति विग्रहवाक्यं दर्शनीयम्। उभयत्रापि एकशेषः एव, एकत्र माता च पितरौ इति अर्थः उच्यते, अन्यत्र पिता च पितरौ इति विग्रहवाक्यं प्रदर्शितम्। कथं माता च पितरौ, पार्वती च परमेश्वरश्च पार्वती परमेश्वरौ इति, अत्र पार्वती माता, परमेश्वरः पिता, अतः माता च इति वक्तव्यम् इति अन्यः कश्चन वदेत्। एवञ्च कथं निर्णयः क्रियते, अयमेव अर्थः अत्र स्वीकार्यः। अर्थनिर्णयः कथं भविष्यति, अथवा इतोपि चिन्तयामश्चेत्, पिता इति पदस्यैव व्युत्पत्त्या कश्चन अर्थः उच्यते। पाति रक्षति इति पिता, यः रक्षति सः पिता।
अथवा यः जनकः सः अपि पिता इति लोके व्यवह्रियते। एवं पूर्वजाः अपि पितरः इति व्यवह्रियन्ते। बहुत्र रघुवंशे एव तत्र तस्मिन् अर्थे पूर्वजाः इत्यस्मिन् अर्थेपि तत्र पितरः इति प्रयोगः दृश्यते। किन्तु अत्र तु कश्चन एकः अर्थः निर्णीयते। अयमेव अर्थः इति निर्णयः कथं क्रियते? यदा बहवः अर्थाः भवितुम् अर्हन्ति, व्युत्पत्त्या कश्चन अर्थः प्राप्यते, रूढः अर्थः कश्चन भवति, एवञ्च अयमेव अर्थः इति कथं निर्णीयते, इदमेव विग्रहवाक्यम् इति कथं निर्णीयते इति सामान्यतः प्रश्नः भवितुम् अर्हति। तदर्थं तत्र कश्चन मार्गोपायः वाक्यपदीये प्रदर्श्यते। आदौ तत्र किमस्ति इति विचिन्त्य ततः परं पुनः एतेषां विषये चिन्तयिष्यामः। अयं कश्चन श्लोकः वाक्यपदीये वर्तते। इदानीं यत् मया दर्शितं तत्सर्वं तत्र पदान्येव दर्शितानि। पदस्य अर्थः कथं निर्णीयते इति प्रश्नः आसीत्, अतः पदान्येव मया प्रदर्शितानि। तत्र कथं किं चिन्त्यते वाक्यपदीये इति चेत्, पृथक् निविष्टतत्त्वानां पृथगर्थानुपातिनां इन्द्रियाणां यथा कार्यं कृते देहात् न कल्पते तथा पदानां सर्वेषां पृथगर्थनिवेशिनां वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। तत्र प्रथमश्लोके उदाहरणत्वेन उदाहरणं दत्तम्, इन्द्रियाणि देहः, तदाश्रित्य उदाहरणत्वेन उदाहरणं प्रदर्शितम्। इन्द्रियाणि वर्तन्ते पृथक् निविष्टतत्त्वानां पृथगर्थानुपातिनाम् इन्द्रियाणां यथा कार्यं देहात् ऋते न कल्पते। यद्यपि सर्वेषामपि इन्द्रियाणां किञ्चित् कार्यमस्ति, हस्तस्य कार्यमन्यत्, हस्तयोः कार्यमन्यत्, पादयोः कार्यमन्यत्, नेत्रेन्द्रियस्य कार्यमन्यत्, श्रोत्रेन्द्रियस्य कार्यमन्यत्, एवं सर्वेषामपि इन्द्रियाणां कार्यं भिन्नं चेदपि कदा तानि सर्वाणि कार्यं कर्तुं क्षमन्ते इति चेत् देहः अपेक्षितः। यदि शरीरमस्ति तर्हि श्रोत्रेन्द्रियं शब्दं गृह्णाति, एवं पद्भ्यां चलनं शक्यते। इन्द्रियाणां कार्यं, यद्यपि सर्वेषाम् अपि इन्द्रियाणां किञ्चित् कार्यं वर्तते, तथापि तत्सर्वं कर्तुं शरीरम् अपेक्षितं। शरीरेण विना इन्द्रियाणां कार्यं भवितुं नार्हति। इन्द्रियाणां यथा कार्यं ऋते देहात् न कल्पते। शरीरेण विना केवलं पादौ वर्तेते चेत् किमपि न भवति, अतः ऋते देहात् न कल्पते। एवं पदानां सर्वेषां पृथगर्थनिवेशिनां, सर्वेषामपि पदानाम् अर्थाः सन्ति, विभिन्नाः अर्थाः अपि दृश्यन्ते, तथापि वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। कथं शब्दानाम् अर्थः अथवा पदानाम् अर्थः ज्ञायते? पदानाम् अर्थनिर्णयार्थं वाक्यम् अपेक्षितम्। यदि वाक्यं किञ्चित् नास्ति तर्हि यद्यपि सर्वेषां पदानां कश्चन अर्थः भवितुम् अर्हति, तथापि तेषाम् अर्थवत्ता, कः अर्थः इति निर्णेतुं न शक्यते। वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। वाक्यं कदा कल्पनीयं भवति? यदि वाक्यं न कल्पितं, पदान्येव वर्तन्ते, तर्हि तेषाम् अर्थः निर्णेतुं न शक्यते। किञ्चित् उदाहरणं दर्शयिष्यामि। एवञ्च इन्द्रियाणां यथा कार्यं ऋते देहान्न कल्पते तथा सर्वेषां पदानां पृथक् अर्थनिवेशिनां, सर्वेषामपि कश्चन अर्थः अस्ति चेदपि वाक्येभ्यः प्रविभक्तानां, यदि वाक्यमिति किञ्चित् नास्ति तर्हि अर्थवत्ता न विद्यते। पदानां कोऽपि अर्थो नास्ति वस्तुतः। उदाहरणं किञ्चित् स्वीकुर्मः। इदानीं किञ्चित् अत्र त्रीणि पदानि वर्तन्ते, गौः, अश्वः, गजः इति उक्तं। कः अर्थः?
सर्वेषां कश्चन अर्थस्तु अस्ति एव। गौः इति पदस्यापि कश्चन अर्थः अस्ति, अश्वः इत्यस्यापि अस्ति, गजः इत्यस्यापि अस्ति। किन्तु एवं पदानाम् उच्चारणेन किमपि न ज्ञायते। इतोपि बहूनि पदानि पठितुं शक्यन्ते, तावता किमपि न ज्ञायते। कदा अस्य अर्थवत्ता सिद्ध्यति, किमपि वाक्यं कल्पनीयं भवति। उदाहरणार्थं मया किञ्चित् वाक्यं कल्पितं, गौः अश्वः गजः इत्येते वर्तन्ते इति यदा वाक्यं कल्पितं तदा कश्चन अर्थः अस्ति। गजः इति अस्ति, सः क्वचित् प्रदेशे अस्ति इति किमपि तद्विषये वक्तुं शक्यते। यदि वाक्यं किञ्चित् नास्ति, वाक्यं किं भवति, एकतिङ् वाक्यम् इति सामान्यतः उच्यते। तिङन्तं किञ्चित् अपेक्षितं, तिङन्तघटितं वाक्यं भवति। एवञ्च तिङन्तपदं यदि नास्ति तर्हि यद्यपि पदानां कश्चन अर्थः वर्तते तथापि तस्य अर्थवत्ता नास्ति एव। यतः किमपि प्रयोजनं नास्ति, किमपि न ज्ञायते तेन। केवलं गौः अश्वः गजः एवं बहूनि पदानि पठ्यन्ते चेदपि किमपि ज्ञायते। कदा किञ्चित् ज्ञानम् उदेति, यदा किञ्चित् वाक्यं क्रियते, किञ्चित् तिङन्तपदं तत्र योज्यते, तदा कश्चन अर्थः तत्र प्राप्यते। गौः अश्वः गजः इत्येते वर्तन्ते। अथवा तत्र यदि किमपि न उक्तं, तत्र दोषः अपि अस्ति, गैः इति जातं गौः। यदि गौः इति उक्तं, सामान्यतः किं क्रियते, अतः एव क्रियापदम् अध्याह्रियते। गौः इत्यस्य गौः अस्ति इत्यर्थः। लोकेष्वपि एवमेव क्रियते। यदि किञ्चित् क्रियापदं नास्ति तर्हि क्रियापदम् अध्याहृत्य अन्वयः क्रियते। अन्यथा यदि क्रियापदं नास्ति तर्हि तत्र अर्थस्य निर्णयः न भवति। अर्थात् किञ्चित् वाक्यम् अपेक्षितं, वाक्यस्तरे एव अर्थः वस्तुतः निर्णीयते। अतः एव इदानीं तत्र प्रसिद्धम् उदाहरणम् अस्ति, द्वारम् इति उक्तं चेत् कश्चन अन्तः प्रविष्टः द्वारम् उद्घाट्य द्वारम् इत्युक्तं। यद्यपि अत्र वाक्यं नास्ति, एकमेव पदं प्रयुक्तं, किन्तु वाक्यं कल्प्यते किञ्चित्, द्वारं पिधेहि इति वाक्यं परिकल्प्य अस्य अर्थः कः इति निर्णीयते। एवम् अतः सर्वेषां पदानां पृथगर्थनिवेशिनां वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। अतः अर्थनिर्णयार्थं प्रथमतः वाक्यं किञ्चित् अपेक्षितं, तदा एव पदानाम् अर्थः निर्णयितुं शक्यते। न केवलं तत्र अर्थविशेषः, यदा बहवः अर्थाः भवन्ति, यथा पूर्वम् अस्माभिः उदाहरणानि दृष्टानि, तत्रापि कथम् अर्थः निर्णीयते, वाक्यमाश्रित्य एव अर्थः निर्णीयते। उदाहरणार्थं गजः अस्ति इति उक्तं चेत्, अतः गजः इति पदस्य कः अर्थः, कथं ज्ञायते? प्रायः गजः अस्ति इति उक्तं मया, अतः गजः नाम कश्चन प्राणिविशेषः इति अस्माभिः निर्णीयते, सः अस्ति इति अर्थः अस्य वाक्यस्य स्यात्। इतोपि वाक्यं दीर्घमस्ति चेत् तदा इतोपि स्पष्टतया किम् इति वक्तुं शक्यते। एतावदेव यदि पदद्वयमेव अस्ति तदा किं वक्तुं शक्यते, गजः इति कश्चन अस्ति, कश्चन प्राणिविशेषः, सः वर्तते इति एतावान् अर्थः निर्णीयते। अथवा अगजा गणेशस्य माता इति उक्तं चेत् अत्रापि गज इति पदमस्ति, किन्तु अत्र तु कश्चन अन्यः अर्थः उच्यते। कथम् अन्यः अर्थः उच्यते? गणेशस्य माता इति पदमस्ति अत्र। एवञ्च अन्यानि पदानि वर्तन्ते इति कारणेन अगजा इति पदस्य गजः प्राणिविशेषसम्बद्धतया अर्थः न क्रियते, किन्तु अगः नाम पर्वतः, अगात् जायते इति अगजा पार्वती, पर्वतस्य अपत्यं स्त्री इत्यर्थे अगजा इति पदम् इति। अत्र अन्यानि पदानि वर्तन्ते इति कारणेन तदाश्रित्य अगजा इति पदस्य कः अर्थः इति निर्णयः क्रियते। यदि वाक्यं किमपि नास्ति तर्हि अर्थस्य निर्णयेपि क्लेशः भवति। एवमेव गजः इति वदति इति उक्तं चेत् इदानीं गजः इत्यस्य अन्यः अर्थः, गजः इति वदति, कः अर्थः?
गजपदम् उच्चारयति इत्यर्थः। ग अ ज अ एतान् वर्णान् उच्चारयति। कथमयम् अर्थः इति ज्ञातम्? इति पदमस्ति। यदा इति पदं योज्यते तदा तत्र आनुपूर्वी एव अर्थः भवति। एवञ्च गजः अस्ति इत्यत्र गजपदस्य अर्थः अन्यः, गजः इति वदति इत्यत्र गजपदस्य अर्थः अन्यः। अयम् अर्थभेदः कथं निर्णीतः इति चेत् तत्र वाक्यमाश्रित्य वाक्ये विद्यमानानि पदानि दृष्ट्वा अस्मिन् वाक्ये अस्य पदस्य अयम् अर्थः इति निर्णयः क्रियते। एवञ्च अतः वाक्यमाश्रित्य पदस्य पदार्थः निर्णीयते। वाक्ये किं भवति? वाक्ये बहूनि पदानि भवन्ति। एवञ्च अन्येन पदेन सह सम्बन्धः कीदृशः वर्तते अस्य पदस्य इति आश्रित्य कः अर्थः इति निर्णेतुं शक्यते। अतः एव तत्र वाक्यपदीये बहवः अंशाः चर्च्यन्ते। कथं तत्र अर्थः यदा एकस्य पदस्य बहवः अर्थाः भवन्ति, कथं विशेषार्थः अयमेव अर्थः इति निर्णयः कथं क्रियते इति विषये तत्र केचन अंशाः वाक्यपदीये चर्च्यन्ते। तान् अंशान् प्रदर्शयिष्यामि। अयं श्लोकः दृश्यते। संसर्गो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यम् औचिति देशः कालः व्यक्तिः स्वरादयः शब्दार्थस्य अनवच्छेदे विशेषस्मृतिहेतवः इति अत्र बहवः अंशाः उक्ताः। कथम् अस्य शब्दस्य अयमेव अर्थः इति निर्णयः कथं क्रियते इति एतैः अंशैः अस्माभिः निर्णीयते अस्य पदस्य अयमेव अर्थः इति। एवञ्च अत्र बहवः अंशाः सन्ति। संसर्गः, विप्रयोगः, साहचर्यं, विरोधिता, अर्थः, प्रकरणं, लिङ्गं, शब्दस्य अन्यस्य सन्निधिः, सामर्थ्यम्, औचिति, देशः, कालः, व्यक्तिः, स्वर आदयः। एवञ्च इतोपि अन्ये अंशाः भवितुमर्हन्ति, एतावन्तः एव इत्यपि न। अतः एव आदयः इति उक्तम्। एतान् सर्वान् अंशान् आश्रित्य कस्मिंश्चित् वाक्ये कस्यचित् पदस्य अयमर्थः इति निर्णयः क्रियते। एकैकस्य उदाहरणानि पश्यामः। संसर्गः, संसर्गो नाम कः? सम्बन्धः। सकिशोरा धेनुः आनीयताम् इति मया वाक्यं प्रयुक्तम्। किशोरपदस्य अर्थद्वयमस्ति। बालकः इत्यपि अर्थः भवितुमर्हति, गोवत्सः इत्यपि अर्थः भवितुमर्हति। अत्र अयमेव अर्थः इति कथं निर्णीयते? धेनुः इति पदमस्ति। एवञ्च धेनुपदसंसर्गात् धेनुपदेन सम्बन्धः वर्तते इति कारणेन अत्र किशोरपदस्य गोवत्सः इति अर्थः निर्णीयते। बालकः इति यदि अर्थः स्वीक्रियते तर्हि प्रायः कदाचित् सम्भवेत्, सामान्यतः सः अर्थः न युज्येत। कदाचित् यदि अर्थः कदाचित् बालकः इत्येव अर्थः युज्येत, किन्तु तदा अयमेव अर्थः इति निर्णेतुम् अन्ये केऽपि अंशाः भवन्ति। यदि तादृशः कोऽपि अंशो नास्ति तर्हि किशोरः, सकिशोरा धेनुः इत्युक्ते गोवत्ससहिता धेनुः आनीयताम् इति अर्थः भवति धेनुपदसम्बन्धवशात्। एवं विप्रयोगः। कृष्णः आगच्छति अद्य इति उक्तं चेत् तत्र कृष्णपदस्य कः अर्थः? प्रथमः अर्थः उत द्वितीयः? केवलं मेसेज् कुर्वन्तु। 1 2 द्वितीयः इति लोकेश महोदयेन। एवञ्च सर्वैरपि द्वितीयः अर्थः एव स्वीकृतः। कथं ज्ञायते द्वितीयः अर्थः इति? यतः अद्य आगच्छति इति अस्ति। अद्य आगमनं प्रायः कदाचित् भवेत्। यदि तुलसीदाससदृशाः वर्तन्ते तर्हि तदा कृष्णः इत्यनेन स एव भगवान् कृष्णः अपि भवितुमर्हति।
किन्तु अत्र तु वासुदेवकृष्णः इति उक्तत्वा प्रायः सः तु अद्य सामान्यतः न आगच्छति इति कारणेन तदा अत्र वाक्यमाश्रित्य कश्चन पुरुषः कृष्णः इति कृष्णाख्यः कश्चन पुरुषः इति अर्थः निर्णीयते। एवञ्च विप्रयोगः अर्थात् कृष्णः चेत् यैः पदैः सह सम्बन्धः भवेत् तादृशपदानि अत्र न दृश्यन्ते। कृष्णः चेत् इदानीम् अर्जुनः इति किमपि अस्ति अथवा वसुदेवः इति पदं वर्तते। एवम् एतादृशपदानि वर्तन्ते चेत् तदा कृष्णपदस्य अयमर्थः इति निर्णेतुं शक्यते। वासुदेवकृष्णः इति अर्थः निर्णेतुं शक्यते। तादृशपदानि अत्र न दृश्यन्ते इति कारणेन अस्माभिः किं निर्णीयते, कश्चन पुरुषः इति अर्थः निर्णीयते। यदि इतोपि दीर्घं वाक्यं स्यात्, उदाहरणार्थं युधिष्ठिरः वदति कृष्णः आगच्छति अद्य इति यदि मया वाक्यं प्रयुक्तं तदा पुनः भवद्भिरुच्यते अत्र वासुदेवकृष्णः इत्यर्थः इति। कथमयम् अर्थः निर्णीतः? इतोप्येकं पदमस्ति अत्र युधिष्ठिरः इति। यदि युधिष्ठिरः वदति तर्हि वासुदेवकृष्णः एव स्यात्, कश्चन पुरुषः भवितुं नार्हति। एवञ्च अर्थस्य निर्णयः कथं भवति इति चेत् वाक्यमाश्रित्य एव। वाक्यस्तरे कानि कानि पदानि सन्ति इति दृष्ट्वा तत्र सम्बद्धं पदमस्ति उत न, एवञ्च येन पदेन सम्बन्धः भवितुम् अर्हति तादृशपदानि सन्ति चेत् अयमर्थः, यदि नास्ति चेत् अयमर्थः इति निर्णयः क्रियते। अत्र तु निर्णेतुं कोऽपि यैः पदैः वासुदेवकृष्णश्चेत् यैः पदैः सह सम्बन्धः इष्टः तादृशपदानि न दृश्यन्ते इत्यतः कश्चन पुरुषः इति अर्थः निर्णीयते। अयमेव विप्रयोगः। एवं साहचर्यं रामलक्ष्मणौ इति उक्तं चेत् कः अर्थः? प्रथमः उत द्वितीयः? बहुभिः द्वितीयः इत्युक्तं, केनचित् कयाचित् प्रथमम् इति उक्तम्। अस्तु। एवञ्च जामदग्न्यः रामः कः? परशुरामः, जमदग्नेः पुत्रः। परशुराम-लक्ष्मणयोः सम्बन्धः अप्रसिद्धः खलु। रामलक्ष्मणौ इति यदा उच्यते तदा दाशरथेः रामस्य अनुजस्य लक्ष्मणस्य च सम्बन्धः साहचर्यं प्रसिद्धम्। अतः यदा रामलक्ष्मणौ इति उच्यते अनुक्षणं किं स्मर्यते? रामो नाम दाशरथिः, लक्ष्मणो नाम तस्य अनुजः इति। यदि अन्यानि कानिचन पदानि सन्ति चेत् अन्योपि कश्चन अर्थः बुध्येत। किन्तु एतावदेव यदि अस्ति सामान्यतः दाशरथिः रामः इत्येव अर्थः बुध्यते, न तु जमदग्नेः पुत्रः इति। किमर्थं? तस्य लक्ष्मणस्य च साहचर्यम् अप्रसिद्धम्। अतः एवं साहचर्यं, तयोः साहचर्यं प्रसिद्धमित्यतः अयमेव अर्थः। एवं लक्ष्मणपदस्यापि रामसाहचर्यात् लक्ष्मणपदस्यापि दाशरथिः इत्येव अर्थः निर्णीयते, रामपदस्यापि स एव अर्थः निर्णीयते। एवं विरोधित रामार्जुनौ युध्यतः इति प्रयुक्तं चेत् अत्र रामः कः? जामदग्न्यः रामः उत दाशरथिः रामः? सर्वैः जामदग्न्यः रामः इति उत्तरं चितम्। एवञ्च तर्हि अर्जुनः कश्चन अन्यः भवेत् खलु। यदि रामः परशुरामः तर्हि अर्जुनः कश्चन अन्यः, अर्थात् कार्तवीर्यार्जुनः इति कश्चन आसीत्, यः तत्र परशुरामस्य कथायां प्रसिद्धः। एवञ्च अर्जुनः इत्यनेन महाभारते अर्थात् युधिष्ठिरस्य अनुजः अर्जुनो न अत्र। कथमयम् अर्थः निर्णीतः? अर्जुनः इत्यनेन कार्तवीर्यार्जुनः इति चेत् राम अर्जुनयोः विरोधः तस्यां कथायामेव प्रसिद्धः। परशुराम कार्तवीर्यार्जुनयोः विरोधः प्रसिद्धः।
दाशरथेः रामस्य युधिष्ठिरानुजस्य अर्जुनस्य च युद्धं कुत्रापि अप्रसिद्धं न श्रुतम्। एवञ्च रामार्जुनौ युध्यतः इति पदं प्रयुक्तं चेत् यद्यपि कः रामः इत्यपि नास्ति, कः अर्जुनः इत्यपि नास्ति, तथापि अनयोः विरोधः क्वचित् प्रसिद्धः इति कारणेन अतः रामः इति पदेन जामदग्न्यः रामः स्वीक्रियते। एवम् अर्जुनः इति पदेन दाशरथिः अर्जुनः स्वीक्रियते। यदि मया किमपि पुनः वाक्ये परिवर्तनं कृतम्, उदाहरणार्थं रामार्जुनौ युध्यतः स्वप्ने इति यदि मया उक्तं तर्हि भवितुमर्हति दाशरथिः रामः एव स्यात्, अर्जुनः युधिष्ठिरस्य अनुजः एव स्यात्। स्वप्ने तु स्यात् खलु, तयोः युद्धं तत्तु मया स्वप्नः दृश्यते, अतः कोऽपि विरोधं तु कर्तुं न शक्नोति। इदानीं तु अर्थः परिवर्तितः। कथम् अर्थः परिवर्तितः? अन्यदेकं पदमागतं स्वप्ने इति, तेन कारणेन अन्यः अर्थः निर्णीतः। एवञ्च अथवा तत्र रामार्जुनौ बालकौ युध्यतः इति यदि उच्यते, कस्यचित् नाम राम इति, कस्यचन नाम अर्जुनः इति, तयोः युद्धं भवति चेत् भवितुमर्हति। एवञ्च प्रश्नः अस्ति चेत् अनन्तरं पृच्छन्तु, अहम् आदौ विषयं निरूपयिष्यामि। एवञ्च अतः अर्थनिर्णयः कथं क्रियते? अन्यानि पदानि कानि सन्ति इति आश्रित्य अयमर्थः उत न इति निर्णयः क्रियते। एवञ्च अस्मिन् विरोधितायाः उदाहरणं किञ्चित् दत्तम्। एवम् अर्थः अत्र प्रयोजनम् इत्यर्थः। कृष्णं वन्दे भवच्छेदाय, भवः नाम संसारः, संसारस्य नाशाय कृष्णं वन्दे इति यदि वदामि तर्हि अत्र कः भवितुमर्हति? वासुदेवः कृष्णः, भगवान् कृष्णः एव भवेत्। कश्चन पुरुषः चेत् सः संसारच्छेदाय सामान्यतः तं कोऽपि न नमस्करोति। अतः अत्र कथं ज्ञातं? भवच्छेदाय इति प्रयोजनम् उक्तं। भवच्छेद संसारनाशनं कः कर्तुं शक्नोति? भगवान् एव कर्तुं शक्नोति। अतः तत् प्रयोजनबोधकं पदं दृष्ट्वा कृष्णपदस्य अयमर्थः इति निर्णयः क्रियते। एवं प्रकरणम् अर्थात् वक्ता श्रोता च जानाति कदा इदं वाक्यं प्रयुक्तम् इति। उदाहरणार्थं राज्ञः पुरस्तात् स्थित्वा कश्चन सेवकः वदति सर्वं जानाति देवः, तदा कः अर्थः भवितुमर्हति? यदि राज्ञः पुरस्तात् सः किमपि पृच्छति राजा, तदा वदति सर्वं जानाति देवः इति। एवं यदा राज्ञः पुरस्तात् स्थित्वा किमपि यदा राजा पृच्छति तदा यदि सेवकः सर्वं जानाति देवः इति वदति, तदा वक्तापि जानाति देवो नाम अत्र राजा एव इति, श्रोतापि जानाति देवो नाम अत्र राजा एव इति। भगवान् इति अर्थः भवितुमर्हति, किन्तु तदर्थम् इतोपि किमपि पदम् अपेक्षितं निर्णेतुम्, अयमेव अर्थः इति। एवञ्च एतादृशस्थानेषु अन्ये प्रायः निर्णेतुं न शक्नुयुः कदाचित्, किन्तु वक्ता जानाति अस्मिन् अर्थे अहं पदप्रयोगं कुर्वन्नस्मि इति, श्रोतापि तत्र कोऽपि विषयः अस्ति सम्बद्धं विषयं सः जानाति इति कारणेन श्रोतापि जानाति अस्य पदस्य अयमेव अर्थः इति। तत् प्रकरणं, प्रकरणेन कदाचित् अर्थस्य निर्णयः क्रियते। तद्विषये राज्ञः विषये राजा सर्वं जानाति, सः सर्वं तत्र तेन अज्ञातं किमपि नास्ति इति यदि चर्चा अस्ति, तदा तादृशस्थानेषु सर्वं जानाति देवः इति उक्तं चेत् अयमेव अर्थः इति निर्णयः क्रियते। एवं लिङ्गं स्ववाच्य एकवृत्तिः तद् अव्यावृत्तिः धर्मः। एवञ्च अर्थविशेषे विद्यमानं पदं प्रयुक्तं चेत् तदा अयमेव अर्थः इति निर्णीयते। उदाहरणार्थं भारतं कपिध्वजं वदति, भारतम् इति पदस्य महाभारतम् इत्यपि अर्थः वर्तते, किन्तु भारतो नाम अर्जुनः इत्यपि अर्जुनः तत्र भगवद्गीतायामपि सम्बोधनमस्ति भारत इति। अत्र कः अर्थः भवितुमर्हति? भारतं कपिध्वजं भारतं वदति।
एवञ्च अर्जुनः इति अर्थः सर्वैः उक्तः। कथं ज्ञातम् अयमेव अर्थः इति? कपिध्वजम् इति विशेषणं वर्तते। यद्यपि भारतपदस्य अर्थद्वयमस्ति तथापि कपिध्वजस्तु अर्जुनः एव। एवञ्च तत्र विशेषार्थे विद्यमानं पदमस्ति। स्ववाच्य एकवृत्तिः अर्थविशेषे अस्ति पदं कपिध्वजः इति। एवञ्च अर्थविशेषे तस्य तु बहवः अर्थाः न वर्तन्ते। तेन कारणेन भारतशब्देन सह कपिध्वजपदं प्रयुक्तम् इत्यतः अतः भारतम् इति पदस्य अर्जुनः इत्येव अर्थः इति निर्णयः क्रियते। एवं शब्दस्य अन्यस्य सन्निधिः प्रसिद्धपदसमभिव्याहारः। रामः इति पदस्य यद्यपि बहवः अर्थाः भवितुमर्हन्ति, दाशरथिः इति दशरथः तु कश्चन प्रसिद्धः पुराणेषु, अतः दाशरथिः इति उक्तं चेत् तत्र रामो नाम अयमेव दशरथस्य पुत्रः एव इति निर्णयः क्रियते। एवं रामः जामदग्न्यः इति उक्तं चेत् रामपदस्य यद्यपि बहवः अर्थाः स्युः किन्तु जामदग्न्यः इति उक्तं चेत् तदा अयमेव इति निर्णयः क्रियते। एवम् अन्यस्य प्रसिद्धस्य पदस्य प्रयोगवशात् अस्य पदस्य अयमर्थः इति निर्णयः क्रियते। एवम् एते सर्वेपि कस्य पदस्य कः अर्थः इति निर्णेतुम् एते सर्वेपि अंशाः सहकुर्वन्ति। एवमेव अन्येपि केचन अंशाः सन्ति। सामर्थ्यं कारणम्। अयं पिकः मधुना मत्तः। मधुशब्दस्य अर्थद्वयमस्ति। चैत्रमासः इत्यपि अर्थो वर्तते। काव्येषु अस्मिन् अर्थे प्रयोगः बहुधा दृश्यते। पुष्परसः इत्यपि अर्थः वर्तते। कः अर्थः अत्र युज्यते? अयं पिकः मधुना मत्तः। पिकः, पिको नाम कोकिलः। कोकिलः कदा कूजति? अत्र कैश्चित् प्रथमः अर्थः आदृतः, कैश्चित् द्वितीयः। एवञ्च कदा कूजति इति विषये परिज्ञानम् अपेक्षितं भवति। सामान्यतः चैत्रमासे कूजति। चैत्रमासकारणेन पुष्परसं पीत्वा कूजति इति अप्रसिद्धम्। एवञ्च पिकः तत्र चैत्रमासे कूजति इति प्रसिद्धम्। कश्चन कूजेत् पुष्परसं पीत्वा, किन्तु पिकस्य विषये तु चैत्रमासविषये बहुत्र काव्येषु सर्वत्रापि चैत्रमासे गायति कूजति इति प्रसिद्धिः वर्तते। वसन्तमासे सम्प्राप्ते काकः काकः पिकः पिकः। एवमेवम्। अतः वसन्तमासे सम्प्राप्ते ज्ञायते कः पिकः इति। अतः मधुशब्दस्य अर्थद्वयम् अस्ति चेदपि अत्र अयमेव अर्थः इति कथं निर्णीयते इति चेत् पिकः इति पदमस्ति, किन्तु पिकस्य चैत्रमासस्य च सम्बन्धः अस्ति इति यदि न ज्ञायते तर्हि पुनः दोषः स्यादेव, यथा इदानीं जातम्। अतः पिकः कदा कूजति इति यदि परिज्ञानमस्ति तर्हि मधुशब्दस्य अर्थः निर्णेतुं शक्यते। इदं कार्यकारणभावः अस्ति अत्र। चैत्रमासः कारणं, तस्मिन् काले सः कूजति। एवम् औचिति अन्वययोग्यत्वं। गच्छति आरुह्य सैन्धवम्। सैन्धवपदस्यापि अर्थद्वयमस्ति। अश्वः इत्यर्थो वर्तते, लवणम् इति अर्थः अस्ति। अत्र कः अर्थः? अत्रापि केनचित् लवणम् इत्यर्थः इति स्वीकृतः। आरुह्य सैन्धवम् आरुह्य गच्छति कश्चन राजा इति चिन्तयतु। एवञ्च कम् आरुह्य गन्तुं शक्नोति? अश्वमेव आरुह्य गन्तुं शक्नोति। अन्वयः अश्वः इति अर्थः स्वीकृतश्चेत् आरोहणम् आरुह्य गमनं च सम्भवति। यदि लवणम् इति अर्थः स्वीकृतः तर्हि आरोहणं, लवणस्य यदि पाषाणमेव अस्ति तर्हि स्यात् आरोहणं, किन्तु गमनं तु इतोपि कष्टकरम्। अतः तत्र अर्थस्य पदेन अर्थात् आरुह्य गच्छति इति पदाभ्याम् अन्वयः भवितुं नार्हति लवणम् इत्यर्थे आदृते। अतः अश्वः इति अर्थः स्वीक्रियते। एवं देशः, राजा नगरे वर्तते इति उक्ते सामान्यतः कः अर्थः युज्यते? तत्र
एवञ्च नृपः इति अर्थः बहुभिः चितः। चन्द्रः इत्यपि केनचित् उक्तं, किन्तु चन्द्रः सर्वत्र दृश्यते, नगरे एव दृश्येत इति नास्ति। किन्तु राजा तु नृपः सामान्यतः नगरे भवति, कदाचित् अन्यत्र भवेत्। किन्तु कस्मिन् प्रकरणे कदा इदं वाक्यं प्रयुक्तम् इति आश्रित्य अर्थः निर्णेतव्यो भवति। किन्तु सामान्यतः नगरे इति अर्थः युज्यते तत्र। क्षम्यतां, तत्र नृपः राजा, तत्र नृपः इति अर्थः चेत् नगरे वसति इति कारणेन सः अर्थः युज्यते। एवं कालः, चित्रभानुः रात्रौ न दृश्यते। चित्रभानुः इत्यस्य सूर्यः इत्यपि अर्थः अस्ति, अग्निः इत्यपि अस्ति अर्थः। आम्, अत्र तु प्रथमः अर्थः युज्यते, यतः अग्निश्चेत् सः रात्रौ अपि दृश्यते एव, रात्रौ न दृश्यते इति वक्तुं न शक्यते। अतः सूर्यश्चेत् रात्रौ न दृश्यते इति भवितुमर्हति। एवञ्च अत्र तु कालबोधकं किञ्चित् पदमस्ति, रात्रिः इति, तदाश्रित्य चित्रभानुपदस्य अयमर्थः इति निर्णयः क्रियते। एवं व्यक्तिः, लिङ्गं लिङ्गादिकम् आश्रित्य मित्रः उदेति। मित्रः इति पदस्य नपुंसकलिङ्गे अन्यः अर्थः, मित्रम् इत्यस्य अन्यः अर्थः। मित्रः इति पुल्लिङ्गे सूर्यः इति अर्थः। अत्र लिङ्गं दृष्ट्वा सूर्यः इति अर्थः निर्णीयते। मित्रः इति अस्ति, उदेति इत्यपि वर्तते, अतः सूर्यः इति अर्थः निर्णीयते। एवं स्वरादयः, आदिपदेन अन्येपि भवितुमर्हन्ति, किन्तु स्वरस्य उदाहरणम् इन्द्रशत्रुर्वर्धस्व इति प्रसिद्धम् उदाहरणम्। अत्र स्वरमाश्रित्य कः समासः इति निर्णयः क्रियते। शत्रुः इत्यस्य शातयिता, नाशयिता इति यदि अर्थः स्वीक्रियते तर्हि इन्द्रस्य शातयिता इत्यपि अर्थः भवितुमर्हति। इन्द्रः शातयिता यस्य इति बहुव्रीहि समासोऽपि शक्यते। एवञ्च वेदे तत्र यत्र इदम् उदाहरणं चर्चितं, वृत्रासुरकथायाम् इदम् उदाहरणं चर्च्यते। एवञ्च तत्र तु इन्द्रः शातयिता यस्य इति अर्थः न इष्टः वस्तुतः। इन्द्रस्य शातयिता इति अर्थः इष्टः आसीत्, किन्तु स्वरदोषेण इन्द्रः शातयिता यस्य इति अर्थः सिद्धः इति उच्यते। एवञ्च स्वरमाश्रित्यापि कदाचित् अर्थस्य भेदः भवति। अथवा सामान्यं लौकिकम् उदाहरणं देयं चेत् गच्छति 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 इति यदि मया पृच्छ्यते तर्हि सः प्रश्नार्थकः जातः। गच्छति इति यदि उच्यते तर्हि कश्चन गच्छति इत्यर्थः खलु। एवञ्च स्वरकारणेन, स्वरवशात् तत्र प्रश्नार्थकत्वम् आगतम्। यदि स्वरे भेदः कल्प्यते तर्हि तदा सामान्यः अर्थः। एवं स्वरः अपि अर्थं निर्णेतुं सहकरोति। एवम् अन्येपि आदयः इत्युक्तम्, अतः अन्येपि अंशाः भवितुमर्हन्ति। अतः किञ्च अर्थस्य निर्णयः, पदार्थस्य निर्णयः कथं क्रियते इति चेत् वाक्यमाश्रित्य एव क्रियते। यद्यपि पदानाम् अर्थाः वर्तन्ते तथापि यथा सर्वेषामपि इन्द्रियाणां किञ्चित् कार्यमस्ति एव, तथापि शरीरेण विना यथा इन्द्रियाणां किमपि प्रयोजनं नास्ति, तथा पदानां यद्यपि अर्थो वर्तते तथापि यदि वाक्यं किञ्चित् नास्ति तर्हि पदानाम् अर्थः अस्ति चेदपि तस्य किञ्चित् प्रयोजनं न भवति। उदात्तादि उदात्तादि भेदेन वेदेपि वर्तते, लोकेपि स्वरभेदः अस्त्येव क्रियते। अतः इदानीं पूर्वतन उदाहरणानि पुनः यदि एवञ्च यदा वयम् अर्थस्य विषये चिन्तयामः अस्माकं बहवः विषयाः ज्ञाताः भवन्ति। उदाहरणार्थं यदा नरसिंहपदस्य कः अर्थः इति मया पृष्टं तदा कः सम्यक् उत्तरं दातुं शक्नोति? यः नरसिंहस्य कथां जानाति, अर्थात् अयं विष्णोः अवतारभूतः, एवञ्च प्रह्लादस्य रक्षकः आसीत्, हिरण्यकशिपोः हन्ता इत्यादिकं सर्वं तत्र कथा अस्ति। यः एतां कथां जानाति
स एव उत्तरं दातुं शक्नोति। केनचित् तत्र उक्तम् अन्तिमं वाक्यं दुष्टमस्ति, तत्र हिरण्याक्षः इति लिखितमस्ति इति। एवञ्च यदि कंसः मारितवान् इति कश्चन न जानाति तर्हि तस्मिन् वाक्ये कोऽपि दोषः न दृश्यते। यदि परिज्ञानम् अस्ति, हिरण्यकशिपोः कथा का अस्ति, नरसिंहस्य कथा का अस्ति इति ज्ञानमस्ति चेदेव इदं वाक्यं समीचीनम्, अत्र अयम् अर्थः, इदं वाक्यम् असमीचीनम् इति निर्णेतुं शक्यते। एवञ्च पदार्थनिर्णयार्थं तत्र बहवः विषयाः ज्ञाताः भवेयुः। यथा द्वितीयम् उदाहरणं यत्र कश्चित् दोषोऽपि कृतः, मधुना मत्तः इत्यत्र यदि अस्माकं पिकस्य मधुमासस्य च सम्बन्धः अस्ति इति परिज्ञानं नास्ति तर्हि दोषः अपि भवितुमर्हति। एवञ्च सम्बद्धविषयः केन पदेन सह अथवा केन सह सम्बन्धः भवितुमर्हति, केन सह सम्बन्धः भवितुं नार्हति इति यदि परिज्ञानं नास्ति तर्हि पदस्य अर्थः कः इति निर्णेतुं न शक्यते। अर्थः कश्चन उच्यते चेदपि तत्र दोषः भवितुमर्हति। एवमेव नरसिंहरावः इत्यत्र द्विधा अर्थः भवितुमर्हति। नरसिंहस्य रावः शब्दः इत्यपि अर्थः भवितुमर्हति। संज्ञापदमपि स्यात्, किन्तु कथं अर्थनिर्णयः क्रियते? यदि कश्चन अत्र प्रधानमन्त्री नाम कः, नरसिंहराव इति कश्चन प्रधानमन्त्री आसीत् इत्यादि विषयाः यदि न ज्ञाताः तर्हि अर्थः निर्णेतुं न शक्यते। एवञ्च पदार्थनिर्णयार्थं प्रथमतः किं द्रष्टव्यं, सम्बद्धानि पदानि कानि, केन पदेन सह प्रयुक्तम् इत्यादिकं प्रथमतः ज्ञातव्यं। पुनश्च केन पदेन सम्बन्धः भवितुम् अर्हति, केन पदेन सम्बन्धः भवितुं नार्हति इत्यपि परिज्ञानम् अपेक्षितम्। एवञ्च विषयज्ञानं यदि नास्ति तर्हि अपि पदार्थः निर्णेतुं न शक्यते। अतः इदानीम् एवञ्च अतः किमुक्तम् अत्र, विशेषस्मृतिहेतवः इति उक्तं श्लोके। यदा बहवः अर्थाः भवितुमर्हन्ति एकस्य पदस्य, तदा विशेषस्मृतिः अयमेव अर्थः इति निर्णयः कथं क्रियते इति चेत् तदा एते सर्वेपि अंशाः तत्र सहकुर्वन्ति। संयोगः, विप्रयोगः इत्यादयः अंशाः विशेषस्मृतिं जनयितुम् एते अंशाः सहकुर्वन्ति। अर्थः, प्रकरणं, लिङ्गं, शब्दस्य अन्यस्य सन्निधिः, सामर्थ्यम्, औचिति, देशः, कालः, व्यक्तिः, स्वरादयः इतोपि भवितुमर्हन्ति। एतान् सर्वान् आश्रित्य तत्र अर्थस्य निर्णयः क्रियते। किन्तु एतदर्थमपि प्रथमतः किमपेक्षितं, परिज्ञानम् अपेक्षितं। यतः संयोगो केन सह, केन पदेन सह, पदार्थेन सह सम्बन्धः भवितुमर्हति, केन सह विरोधः अस्ति इत्यादि ज्ञानं यदि नास्ति तर्हि वाक्यं दृष्ट्वापि अर्थनिर्णयः कर्तुं न शक्यते। अतः एतादृशं विषयज्ञानं यदि अस्ति तर्हि संयोगादिकं सर्वम् अवलोक्य अस्य पदस्य कः अर्थः इति निर्णयः भवितुमर्हति। पुनः एतानि पदानि वाक्यानि यदि पश्यामः किमस्ति, नरसिंहः स्तम्भं विदार्य प्रत्यक्षी भवति इति प्रथमवाक्यम्। अतः स्तम्भं विदार्य इति अस्ति। एवञ्च स्तम्भस्य विदारणं नरसिंहस्य कथायां प्रसिद्धं, भगवतः नरसिंहस्य कथायां प्रसिद्धम्। अतः वाक्यं दृष्ट्वा स्तम्भं विदार्य प्रत्यक्षी भवति एतानि पदानि प्रयुक्तानि इति कारणेन यदि कश्चन नरसिंहस्य कथां जानाति तर्हि सः वक्तुं शक्नोति नरसिंहपदस्य अत्र अयमर्थः, भगवान् एव अत्र विवक्षितः इति। नरसिंहस्य पिता उमेशः इति यदि वाक्यम् अस्ति तदा तु कश्चन वदति, कोऽपि कश्चन नरसिंहः अत्र ग्रामे विद्यमानः कश्चन स्यात् यस्य पिता उमेशः इति वर्तते, अयं तु उमायाः ईशः अपि न, भगवान् नरसिंहोऽपि न इति निर्णयः कथं क्रियते, वाक्यं दृष्ट्वा। अतः पितृपुत्रसम्बन्धः उक्तः, नरसिंहस्तु साक्षात् तत्र स्तम्भं विदार्य प्रत्यक्षी भवति, कश्चन पिता काचित् माता आसीत् इति कथायां तु नास्ति। अतः तादृशकथां वयं जानीमः, अर्थात् शब्दप्रमाणेन तत्र ज्ञातमस्ति इति कारणेन द्वितीयवाक्यस्य नरसिंहपदस्य अयं तु अर्थो न, किन्तु कश्चन अन्यः अर्थः इति अस्माभिः निर्णीयते। एवं तृतीयवाक्ये नरसिंहरावं श्रुत्वा हिरण्यकशिपुः भीतः। कथं नरसिंहपदस्य भगवान् इति अर्थः निर्णीतः, हिरण्यकशिपुः इति पदमस्ति, तेन सह सम्बन्धः भगवतः नरसिंहस्य भवितुमर्हति।
अतः रावम् इत्यस्य कश्चन अर्थविशेषः अस्माभिः निर्णीयते। कः रावो नाम शब्दः, नरसिंहस्य रावः नरसिंहरावः। एवञ्च नरसिंहस्य शब्दं श्रुत्वा हिरण्यकशिपुः भीतः इति वाक्यस्य अर्थः इति अर्थः निर्णीयते। द्वितीय अग्रिमवाक्ये अपि यदि राव इति पदम् अस्ति चेदपि तस्य अर्थः अन्यः इति अस्माभिः निर्णीयते। कथं निर्णीयते? भारतस्य इति अस्ति पदं, प्रधानमन्त्री इति पदमस्ति, एतानि पदानि प्रयुक्तानि चेत् तदा नरसिंहरावपदस्य कश्चन अर्थः अन्यः भवेत्, काचित् व्यक्तिः एव भवितुमर्हति, संज्ञापदं भवितुमर्हति इति सम्बद्धानि पदानि कानि इति दृष्ट्वा अस्यापि वाक्यस्य अर्थः निर्णीयते। चतुर्थवाक्ये यद्यपि तत्र वाक्यं द्रष्टुं समीचीनमेव भाति, तथापि अत्र किमस्ति? नरसिंहः हिरण्याक्षस्य निहन्ता इति प्रयुक्तम्। यः कथां जानाति सः जानाति हिरण्याक्षस्य न, किन्तु हिरण्यकशिपोः निहन्ता इति। एवञ्च अस्मिन् वाक्ये दोषः अस्ति इत्यपि कथं निर्णीयते इति चेत् अस्माकं विषयज्ञानमस्ति, विषयज्ञानमस्ति इति कारणेन कस्य निहन्ता न इति वयं जानीमः। अतः अत्र यद्यपि वाक्यस्य अर्थः अस्ति इति भाति, किन्तु अर्थो नास्ति, नाम इदं दुष्टं वाक्यम्, असमीचीनं वाक्यम् इति अस्माभिः उच्यते। एवञ्च अर्थनिर्णयार्थं, वाक्यार्थं, पदार्थनिर्णयार्थम् अथवा इदं वाक्यं समीचीनम् असमीचीनम् इत्यादिकं निर्णयितुं प्रथमतः किमपेक्षितं? विषयज्ञानम् अपेक्षितम्। विषयज्ञानं यदि अस्ति तर्हि केन पदेन सम्बन्धः भवितुमर्हति, केन पदेन सम्बन्धः भवितुं नार्हति इत्यादिकम् आश्रित्य अर्थस्य निर्णयः, अस्य पदस्य अयमर्थः अथवा अस्य वाक्यस्य ततः परम् अस्य वाक्यस्य अयमर्थः निर्णीयते। एवं पुनः एतानि पूर्वं दृष्टानि उदाहरणानि। गौः अश्वः गजः इति उक्तं चेत् अस्य कोऽपि अर्थो नास्ति। किमर्थम्? इदं वाक्यं न, तत्र आकाङ्क्षायाः समाप्तिः परिसमाप्तिर्न भवति। गजः किं करोति किमपि न ज्ञायते। अतः यद्यपि अस्य अर्थः अस्ति तथापि तत्र इदम् अनेन अर्थज्ञानं तु न भवति, अतः अर्थः नास्ति इति परिगण्यते। किन्तु गौः अश्वः गजः इत्येते वर्तन्ते इति उक्ते अस्य कश्चन अत्र गजपदस्यापि अर्थः वर्तते, वाक्यस्यापि अर्थः वर्तते। एवं त्वं गज इति उक्तं चेत् अत्र गजपदस्य कः अर्थः? अत्र गज इति क्रियापदमपि अस्ति, गजति इति। गजति गजतः गजन्ति, लोट् लकारे गज इति भवति। अत्र त्वम् इति पदं प्रयुक्तम् इत्यतः किं निर्णीयते? इदं सम्बोधनं न, प्रायः इदं क्रियापदम्। हे गज इत्यपि भवितुमर्हति सम्बोधनं, किन्तु त्वं गज इति अस्ति। त्वं युष्मच्छब्दस्य प्रयोगः मध्यमपुरुषे भवितुमर्हति। अतः युष्मच्छब्दसम्बन्धात् गज इति पदस्य, गज इति पदेन इदं तिङन्तम् अभीप्सितम् इति निर्णीयते। इदं तु दृष्टम्, अगजा गणेशस्य माता इति। एवं गजः इति वदति, इदमपि पूर्वं दृष्टं। साधारणनराङ्गुल्या 30 अङ्गुलको गजः। अत्र गज इति पदस्य अन्यः एव अर्थः। गजः नाम इदं परिमाणविशेषः, अत्र परिमाणं गजः, एकः गजः नाम परिमाणम् उच्यते। गजपरिमाणस्य विवरणम् अस्मिन् वाक्ये कृतमस्ति। साधारण नर अङ्गुल्या 30 अङ्गुलकः गजः। एवञ्च अस्य अत्र गजपदस्य अर्थः कथं निर्णीयते? अत्र साधारण नराङ्गुल्या 30 अङ्गुलकः इति विवरणमस्ति। अतः परिमाणवाचकं पदं न तु प्राणिवाचकम् इति निर्णयः क्रियते। एवं महिषासुरपुत्रोऽसौ समायाति गजः इति उक्ते अत्र कः अर्थः? महिषासुरस्य कश्चन पुत्रः गजः इति कश्चन असुरः। अयं कश्चन अन्यः एव, प्राणिविशेषोऽपि न, क्रियापदमपि न, परिमाणबोधकं पदमपि न। इदं कथं ज्ञातं? महिषासुरपुत्रः इति अस्ति विशेषणम्। अतः अत्र गजो नाम गजासुरः इति कश्चन अर्थः इति निर्णयः क्रियते। एवं वाक्यं दृष्ट्वा वाक्ये कानि पदानि वर्तन्ते इति आश्रित्य पदस्य अर्थः निर्णीयते। कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु, ततः परं पुनः अग्रे
अग्रिमं विषयं सम्बद्धमेव विषयं कैश्चित् केचन हस्तं मुद्रितवन्तः। एकनिमेषं द्रष्टुं शक्यते वा? किं शिवपादमण्डल महोदयः प्रश्नः अस्ति वा? अस्ति, हस्तः उद्धृतः दृश्यते। अस्तु, कस्यापि प्रश्नः अस्ति वा पाठितेषु विषयेषु? अस्तु, प्रायः नास्ति इति चिन्तयामि। कानिचन कैश्चित् विलिख्य प्रेषितं किल? एकं निमेषं तत् पश्यामि। उदात्त स्वरितभेदेन स्वरस्य विषये प्रायः पृष्टम् अनुजमहोदयेन। स्वरो नाम अत्र उदात्तः अनुदात्तः इत्यादिकम् आश्रित्य कः अर्थः? उदाहरणार्थं तृच् प्रत्ययः चेत् स्वरः अन्यः भवति, तृन् प्रत्ययश्चेत् स्वरः अन्यः। तृच् चेत् चित् चकारः इत्, चकारः इति चेत् तस्य स्वरः अन्यः। तृन् प्रत्यये नकारः इत्, तदा स्वरः अन्यः, यद्यपि रूपं समानम्। उदाहरणार्थं कर्ता इति रूपं साधितं चेत् तृच् प्रत्यये कृतेपि कर्ता इत्येव, तृन् प्रत्यये कृतेपि कर्ता इत्येव। तर्हि कः प्रत्ययः इति कथं ज्ञायते? स्वरभेदेन ज्ञायते। वेदे, लोके तु न ज्ञायेत, वेदे तु स्वरभेदेन कः प्रत्ययः इति निर्णीयते। तद्वशात् अर्थभेदोऽपि अस्ति। तृच् प्रत्ययस्य अर्थः कर्तृर्थे तृच्, तृन् प्रत्ययस्य अर्थविशेषो अस्ति क्षीर तद्धर्म तत्साधु कार्येषु इति अर्थविशेषे तृन् विधीयते। एवञ्च इदं स्वरेणेव निर्णयितुं शक्यते। येधवृद्धौ इति अस्ति किल? आम्, स च धातुपाठः अपि उदात्तस्वरेण पाठितः इति तदेव किल? आमाम्, तत्र तु उदात्तस्वरेण पाठितः इति मया श्रुतमस्ति। एवम् एवम्। इदानीं भवादृशैः तथा न पाठ्यते। परम्परायामपि तथा नास्ति। तदेव वयं दोषः न उच्यते, परन्तु तत्र तथा अस्ति किल? आमां, सत्यमाचार्य। तदेव तदपि उदाहरणं भवितुमर्हति इति। तत्र तु अंशद्वये एकं तु धातुः कश्चन स्वरः भवति, अनुबन्धस्यापि कश्चन स्वरः भवति। कश्चन स्वरः भवति, तदेव कथयति। एवं। यतः इदानीं व्यवहारे तु स्वरेण न पाठ्यते। आमाम्। अतः अस्माकं तु छात्राणां तु तादृशं ज्ञानं न भवति। आमाम्, अस्माकमपि क्लेशः। वास्तविकमस्ति तत् कथयामि। तदेव किल? आमाम्। अनेन एवम् अनुमीयते व्यवहारः, स्वरयुक्तः व्यवहारः कदाचित् आसीत् इति। आम्। तदानीमेव पाणिनिना एवं तु धातुपाठः प्रोक्तः स्यात्। एवम् एवं सत्यं। पुनः अष्टाध्याय्यामपि सहितेन अधिकारः इति सूत्रं तदस्ति। पाणिनिना तु सस्वर अष्टाध्यायी पाठोऽपि कृतः आसीत् इति उच्यते। किन्तु उदात्तस्वरेण एतस्य पठनं न भवति चेत् इदानीं तु वृद्ध्यर्थकः न भवेत् इति। नाम इडागम निर्णयः स्वरमाश्रित्य क्रियते। तदेव तथा मया श्रुतमस्ति। इडागमस्य निर्णयः पुनः अनुदात्तः अत्र आत्मने पदित्वं वैपदित्वम् इत्यादिकं। अस्तु, अन्येषां यदि प्रश्नाः भवन्ति चेत्। अत्र कस्यचन प्रश्नः आसीत् आचार्य। रवि परित्यज्य रवेः प्रश्नस्य अवसरः नास्ति। पठन् अस्ति। मेसेज् आगतमासीत्। संसर्गः साहचर्यं। संसर्गः इति सम्बन्धः इत्यर्थे प्रयुक्तम्। इदानीं तत्र यदा साहचर्यम् इति उच्यते
तदा द्वयोः सहभवनं प्रसिद्धं। यथा रामार्जुनयोः सहभवनं, रामलक्ष्मणयोः सहवासः सहभवनं प्रसिद्धमस्ति कथायां। तत्तु साहचर्यम् इत्यनेन विवक्षितं। संसर्गः इत्यनेन इदानीं तत्र सकिशोरा गौः इति प्रयुक्ते गौः इति पदमस्ति, तत् सम्बन्धात् अस्य अयमर्थः इति निर्णीयते। सर्वदा तत्र गौः वत्सेन सह एव भवति इति नास्ति, किन्तु पदान्तर संसर्गात् सम्बन्धात् कश्चन अर्थः निर्णीयते। साहचर्यं नाम द्वयोः अपि सहवासः प्रसिद्धश्चेत् साहचर्यम्। अस्तु, अन्यत् किमासीत्? गौः अश्वः गजः इत्येते वर्तन्ते इति वाक्यं पुनः एकवारं वदन्ति। आम्, गौः अश्वः गजः इति प्रथमवाक्ये प्रथमपङ्क्तिः या दृश्यते तस्य कोऽपि अर्थो नास्ति। अतः एव भाष्यादिषु अपि चर्च्यते, अन्यत्रापि आकाङ्क्षाविरहात् इति उच्यते। तत्र क्रियापदं किमपि अपेक्षितम्, अन्यथा अस्य अर्थः कोऽपि नास्ति। द्वितीयस्य वाक्यस्य तु अर्थो वर्तते। किमर्थं? क्रियापदमस्ति, गौः अश्वः, दोषः अस्ति, गौः अश्वः गजः इत्येते वर्तन्ते इति क्रियापदं प्रयुक्तं चेत् तदा कश्चन अर्थः बुध्यते, अस्तु क्वचित् प्रदेशे एते सर्वेपि सन्ति इति। एवञ्च क्रिया वाक्यं किञ्चित् अपेक्षितम्, एकतिङ् वाक्यम्, एकं तिङन्तं तु अपेक्षितम्, अन्यथा अध्याहृत्य वा अर्थो वक्तव्यो भवति। अन्यथा केवलं पदानि वर्तन्ते चेत् तदा कोऽपि, यद्यपि कश्चन अर्थः अस्ति एव, तथापि तेन किमपि न ज्ञायते, अतः अर्थः नास्ति इति उच्यते, प्रयोजनं किमपि न भवति इत्यतः। देशः कालः इति द्वयम् औचिति इत्यत्रैव अन्तर्भावयितुं शक्यते। आम्, नमः। अन्तर्भावयितुं शक्यते, इतोपि अनेके भेदाः अपि कल्पयितुं शक्यन्ते। एते तु केवलं तत्र सूचनार्थम् उक्ताः। एवम् अनेकान् अंशान् आश्रित्य वयम् अर्थस्य निर्णयं कुर्मः इति। अतः एव अत्र स्वरादयः इत्यपि उक्तम्। अनेके अंशाः भवन्ति, तदाश्रित्य अर्थः निर्णीयते इति। अस्तु, अतः एतावदेव एवमेव इत्यपि न। पुनः तत्रापि वाक्यपदीयेपि एषा प्राचीनकारिका इति उच्यते। अन्यः कोऽपि प्रश्नः, केचित् हस्तः उद्धृतः दृश्यते, इति प्रश्नः अस्ति वा? अन्यथा अग्रे सरामः। नमस्ते महोदय, भवद्भिः एकं वाक्यं तत्र गच्छति इति स्वरादयः इति इत्यत्र लिखितं, तस्य अर्थः कः? इन्द्रशत्रुः वर्धस्व इत्यस्य किं वाक्यं? गच्छति इति आसीत्, सः प्रश्नार्थकः वा सूचनार्थकः वा भवति इति उक्तं खलु? अत्र अस्ति वा कुत्रापि? तत्र औचिति मध्ये वर्तते किल, औचिति गच्छति आरुह्य सैन्धवम् इदं वाक्यं स्वरे आसीत् आचार्य, स्वरे गच्छति तर्हि प्रश्नः तदा मया अत्र न लिखितं, किन्तु आम्, यदि गच्छति इति प्रश्नार्थकः इति निर्णीयते खलु व्यवहारविषये। आमां, सामान्य व्यवहारविषये एव उक्तम्। आम्, गच्छति गच्छति अनयोः अर्थभेदः व्यवहारे कल्प्यते। एकः प्रश्नार्थकः, स्वरभेदः नास्ति खलु? आमां, स्वरभेदो नाम अहं वैदिकस्वरप्रक्रियाविषये न वदन्नस्मि, किन्तु कश्चन स्वरे भेदः अस्ति खलु। गच्छति नाम स्वररीत्यापि अयं स्वरित उच्चारणमेव श्रूयते, तदाश्रित्य उक्तं। लोके स्वरभेदेन अर्थभेदः क्रियते इति। टोन मॉड्युलेशन, टोन मॉड्युलेशन। स्वरः नाम अच्छन, अ इ उ एते स्वरः न, स्वरः नाम उदात्तादिस्वराः। स्वरः पदस्यापि अर्थद्वयम् अस्ति खलु। अस्तु, अग्रे सरामः। इन्द्रशत्रुवर्धस्व इत्यस्य कः अर्थः इति इदानीं चर्चितं। नाम इन्द्रस्य शातयिता इति एकः अर्थः, इन्द्रस्य निहन्ता
भवेत् वृत्रासुरः इति कारणेन यज्ञः कृतः। इन्द्रः निहन्ता यस्य इत्यपि अर्थः भवितुमर्हति। तदा इन्द्रः एव मारयिता भवति। किञ्च वस्तुतः स्वरभेदेन स्वरदोषेण इन्द्रः निहन्ता यस्य इति अर्थः सिद्धः। अतः एव वृत्रासुरः इन्द्रेण मृतः इति कथा। तां कथां तु भवन्तः प्राप्तुं शक्नुवन्ति, जालस्थानेषु लभ्यते एव। अस्तु, एवञ्च कानिचन उदाहरणानि स्वीकृत्य चिन्तयामः। इदानीं पूर्वं यः श्लोकः दृष्टः, वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। एवञ्च कः अर्थः अत्र इति कथं निर्णीयते? प्रथमतः तत्र पिता इति पदस्य कः अर्थः? जगतः पिता इति वर्तते। एवञ्च जगत् पाति इत्यपि अर्थे, पाति रक्षति इति धात्वर्थः यः सः युज्यते एव। अथवा पुनः सर्वस्यापि भगवतः एव सृष्टिः जायते इत्यर्थे जनकः इत्यपि अर्थः भवितुमर्हति। विरोधस्तु कोऽपि नास्ति अत्र। एवञ्च पिता एवञ्च किन्तु पूर्वजाः इति अर्थस्तु न युज्यते। किमर्थं? जगतः पितरौ इति अस्ति, अतः एते अनयोः कश्चन अर्थः अत्र युज्यते। पुनश्च विग्रहवाक्यं किं भवितुमर्हति इति कथं निर्णीयते? अत्र पार्वतीप इत्यपि विग्रहवाक्यं भवितुमर्हति, कैश्चित् तथापि चर्चा क्रियते। किन्तु अत्र उपमानमपि अस्ति। वागर्थाविव सम्पृक्तौ पार्वती परमेश्वरौ इति प्रयुक्तम्। तत्र कालिदासेन किं कृतमस्ति? वाक् इति स्त्रीलिङ्गपदं प्रयुक्तम्, अर्थः इति पुल्लिङ्गपदं प्रयुक्तम्, तद्वत् सम्पृक्तौ इति उक्तम्। एवञ्च एकं स्त्रीलिङ्गपदम् एकं पुल्लिङ्गपदं प्रयुक्तं, तदाश्रित्य तद्वत् पार्वती परमेश्वरौ सम्पृक्तौ इति अनेन उच्यते। अतः तत्र वाक् पार्वती वाक्तुल्या, एवञ्च परमेश्वरः अर्थतुल्यः अर्थसदृशः इति यदि स्वीक्रियते तर्हि तत्र स्त्रीलिङ्गपुल्लिङ्गपदप्रयोगस्यापि किञ्चित् औचित्यं भवितुमर्हति। अतः पार्वती च परमेश्वरश्च इति अर्थः चेत् तदा तत्र उपमानमपि सम्यक्तया युज्यते इति पदानि दृष्ट्वा अयम् अर्थः अतः एतादृशं विग्रहवाक्यं निर्णीयते। यदि पार्वती च परमेश्वरश्च इति यदि अर्थः निर्णीयते, विग्रहवाक्यं एतादृशम् इति यदि निर्णयः क्रियते, तर्हि पितरौ इत्यत्रापि विग्रहवाक्यं किं भवेत्? माता च पिता च इत्येव भवेत्। अतः तस्यापि विग्रहवाक्यं निर्णेतुं शक्यते। एवञ्च कानि पदानि प्रयुक्तानि इति दृष्ट्वा पितरौ इत्यत्र विग्रहवाक्यं किं, कः अर्थः इति निर्णेतुं शक्यते। इतोपि किञ्चित् अत्र चिन्तयामः। केवलम् अर्थनिर्णयः कथं क्रियते इत्यस्यैव उदाहरणानि एतानि सर्वाण्यपि। इदानीं वागर्थौ चत्वारि वाक्यानि सन्ति, अतः मया वाक्यानि पृथक् लिखितानि। वागर्थौ सम्पृङ्क्तः वृथादिगणे वर्तते धातुः, अतः सम्पृङ्क्तः इति द्विवचनं। वागर्थौ सम्पृङ्क्तः। इदानीं व्याकरणभाष्ये भवद्भिः चर्चा दृष्टा पूर्वं। सिद्धे शब्दार्थसम्बन्धे इति चर्चा आसीत्। शब्दः अर्थः तयोः सम्बन्धश्च सिद्धः नित्यः इति चर्चा भाष्ये आसीत्। एवञ्च वागर्थौ सम्पृक्तः अथवा वागर्थयोः कश्चन सम्बन्धः वर्तते इति उक्ते। अत्र अर्थपदस्य कः अर्थः इति कथं निर्णीयते? अर्थपदस्यापि बहवः अर्थाः सन्ति। सम्पत् इति अर्थः वर्तते, प्रयोजनम् इति अर्थः अस्ति। एवम् अर्थपदस्य बहवः अर्थाः वर्तन्ते। किन्तु अत्र अर्थः इति पदस्य शब्दार्थः इत्यर्थे एव अर्थपदं वर्तते इति अस्माभिः निर्णयः क्रियते। कथम् अस्माभिः निर्णयः क्रियते इति चेत् शब्दार्थसम्बन्धयोः विषये चर्चा बहुत्र शास्त्रे अस्ति। तथा इदानीं मया दर्शितं सिद्धे शब्दार्थसम्बन्धे इति चर्चा भवद्भिः दृष्टा। एवं शब्दार्थसम्बन्धविषये चर्चा अस्ति इति कारणेन
वागर्थाविव सम्पृक्तौ इति पदस्य वागर्थौ इव नित्यसम्बद्धौ इति अर्थः वक्तुं शक्यते। यद्यपि नित्य इति पदम् अत्र नास्ति, शास्त्रान्तरे इयं चर्चा अस्ति इत्यतः अस्य पदस्य वागर्थौ इव वागर्थौ सम्पृक्तौ वागर्थौ नित्यसम्बद्धौ इति वयम् अर्थं कल्पयितुं शक्नुमः। अर्थपदस्य अयमेव अर्थः इति निर्णयितुं शक्नुमः। एवं पार्वती परमेश्वरौ इति विग्रहवाक्यदृष्ट्यापि अर्धनारीश्वरः इत्यादि विषयाः प्रसिद्धाः वर्तन्ते अन्येषु शास्त्रेषु। अतः पार्वती इति विग्रहवाक्यं चेत् अन्यत्र या चर्चा अस्ति तेन सह युज्यते। अतः पार्वती च परमेश्वरश्च इति विग्रहवाक्यं सामान्य परिकल्प्यते। एवं तत्र अन्येषु शास्त्रेषु विद्यमानाः अर्थात् विषयज्ञानमपि अपेक्षितं भवति अर्थस्य निर्णयार्थं। यदि शब्दार्थसम्बन्धविषये या चर्चा अस्ति तां चर्चामिति न जानीमः तर्हि वागर्थ एव सम्पृक्तौ इत्यस्यापि एतादृशं पदं किमर्थमस्ति, किमर्थं नित्यसम्बन्धः इति उच्यते, नित्यसम्बन्धः पार्वती परमेश्वरयोः नित्यसम्बन्धोऽपि अन्यत्र प्रसिद्धः, तादृशविषयाः यदि न ज्ञायन्ते तर्हि अत्र शब्दार्थः वाक्यार्थश्च कर्तुं न शक्यते। एवम् अहम् अत्र किमस्ति वागर्थप्रतिपत्तये इति अस्ति। प्रतिपत्तिः इति व्याकरणरीत्या यदि चिन्त्यते धातुः कः, पदिल्गतौ इति धातुः। गच्छति इत्यर्थे अयं धातुः वर्तते। किन्तु सर्वेपि गत्यर्थकाः धातवः ज्ञानार्थकाः इत्यपि स्वीक्रियते। यथा गच्छति अवगच्छति, अवगच्छति जानाति इत्यर्थः, किन्तु केवलं सः बालकः गच्छति इत्युक्ते गति गमनक्रियायाः कर्ता इति अर्थो भवति। एवं तद् अर्थविशेषः अत्रापि यद्यपि पदल् गतौ इति धात्वर्थः तथापि अत्र ज्ञानार्थकः अयम् इति स्वीक्रियते। किमर्थं वागर्थौ प्रतिपद्ये अथवा वागर्थप्रतिपत्तये इति अस्ति। वागर्थयोः गतिः भवितुं नार्हति, अवगतिरेव भवितुम् अर्हति। अतः वागर्थपदसम्बन्धात् प्रतिपत्तिपदस्य अयमेव अर्थः ज्ञानार्थकः अत्र इति निर्णयः क्रियते। एवं पितरौ पितृशब्दस्य विषये अपि चर्चा कृता। एवं पुनश्च न केवलं कस्य पदस्य कः अर्थः इति निर्णयः केवलं न, का विभक्तिः प्रयोक्तव्या इत्यादि निर्णयः अपि पदार्थमाश्रित्य शब्दस्य कः अर्थः अथवा पदस्य कः अर्थः निर्णयमाश्रित्य एव का विभक्तिः इत्यादि अपि निर्णीयते। पञ्चमी कदाचित् पञ्चम्याः षष्ठ्याश्च रूपं समानं भवति, अथवा द्वितीयाविभक्तिबहुवचनस्य पञ्चम्याश्च कदाचित् रूपं समानं भवति। किन्तु कथं निर्णयः क्रियते? वाक्यार्थमाश्रित्य एव। वाक्ये कुत्र अन्वयः भवितुमर्हति इदं पदम् इति आश्रित्य का विभक्तिः इति निर्णयः क्रियते। सामान्यतः संस्कृते कथं क्रियते? क्रियापदमाश्रित्य वाक्यार्थः निर्णीयते। अतः क्रियापदमेव प्रधानं, वाक्यम् इति वक्तुं क्रियापदं भवेत्, तिङन्तं पदं भवेत्। सामान्यतः कदाचित् कृदन्तं पदमपि भवति। वन्दे इति अत्र क्रियापदमस्ति। वन्दे इति क्रियापदमाश्रित्य तत्र कानि कारकाणि वर्तन्ते इति सामान्यतः आलोच्यते। वन्दे इदानीं पार्वती परमेश्वरौ इति वर्तते। पार्वती परमेश्वरौ इति प्रथमाविभक्ति द्विवचनमपि भवितुमर्हति, द्वितीयाविभक्ति द्विवचनमपि भवितुमर्हति। एवञ्च कथं निर्णयः क्रियते? वन्दे इति क्रियापदमस्ति, यदि प्रथमाविभक्ति द्विवचनं चेत् वन्दनक्रियायाः कर्तृपदं भवेत्। पुनश्च वन्दे इति एकवचनम् अस्ति, पार्वती परमेश्वरौ तु द्वौ वर्तेते। पुनः वन्दे इति उत्तमपुरुषप्रयोगः कृतः, पार्वती परमेश्वरौ इति यदि प्रयोगः वर्तते तर्हि वन्देते इति प्रथमपुरुषद्विवचनप्रयोगः भवेत्। एवञ्च कर्तृत्वेन अन्वयः भवितुं नार्हति वन्दे इति क्रियापदेन सह। अतः किं भवितुमर्हति? कर्मत्वेन अन्वयः भवितुमर्हति। इदं कर्मपदं भवितुमर्हति। कर्मपदं द्विवचने अपि भवितुमर्हति, बहुवचने अपि स्यात् कर्तरिप्रयोगे। एवञ्च पार्वती परमेश्वरौ इति द्वितीयाविभक्ति द्विवचनम् इति निर्णयः क्रियते। कथं निर्णीतं? वन्दे इति क्रियया सह सम्बन्धः कीदृशः इति आश्रित्य
अस्माभिः निर्णयः कृतः इदं तत्र कर्मपदम् इति, अतः तत्र द्वितीयाविभक्तौ अस्ति इति निर्णयः कृतः। एवं तस्य विशेषणानि वर्तन्ते, पितरौ सम्पृक्तौ वागर्थाविव इति सर्वाणि विशेषणानि तस्यैव पार्वतीपरमेश्वरौ इत्यस्य। वन्दे इति अस्य उत्तमपुरुषप्रयोगः, अतः अहमिति किञ्चित् पदं कदाचित् भवति, कदाचित् अध्याह्रियते। कथं निर्णीयते अध्याहर्तव्यम् इदमेव पदम् इति? पुनः क्रियापदम् आश्रित्य। वन्दे इति उत्तमपुरुषप्रयोगश्च अहम् इति अध्याहार्यं, मध्यमपुरुषश्चेत् तत्र त्वम् इति अध्याहार्यं, यदि नास्ति कश्चन इति किञ्चित् पदम् अध्याहार्यम् इति क्रियापदमाश्रित्य तत्र निर्णयः क्रियते। अन्यदेकं पदमस्ति वागर्थ प्रतिपत्तये इति उक्तम्। अत्रापि कश्चन विशेषः वर्तते। अत्र चतुर्थी कस्मिन् अर्थे? कारकम् इति किञ्चिदस्ति खलु, क्रियया सह सम्बन्धः कीदृशः इति आश्रित्य कारकाणि वर्तन्ते। 6 कारकाणि सन्ति: कर्तृकारकं, कर्मकारकं, करणकारकं, सम्प्रदानम्, अपादानम्, अधिकरणम् इति 6 कारकाणि। क्रियया सह पदार्थस्य सम्बन्धः कीदृशः अस्ति इति आश्रित्य किं कारकम् इति निर्णयः क्रियते। चतुर्थी सामान्यतः किं कारकं चेत् चतुर्थी भवति? सम्प्रदानकारकं चेत् चतुर्थी विभक्तिः भवति। उदाहरणार्थं बालकाय ददाति, बालकाय धनं ददाति इति उक्ते कर्म यं प्रति गच्छति तत् सम्प्रदानं भवति। अतः बालकाय धनं ददाति इत्यत्र इदं सम्प्रदानकारकं, सम्प्रदानकारकम् इत्यतः चतुर्थी विभक्तिः इति निर्णयः क्रियते। किन्तु अस्मिन् वाक्ये प्रतिपत्तये इति चतुर्थी अस्ति, किन्तु इदम् अस्य अर्थः कः? सम्प्रदानकारकं भवितुं नार्हति। सम्प्रदानकारकं किं भवति? कर्म यं प्रति गच्छति तत् सम्प्रदानम्। अतः कर्मपदं किं? पार्वती परमेश्वरौ इति कर्म, तत् यं प्रति गच्छति तत् सम्प्रदानं भवितुमर्हति, किन्तु तथा तु वाक्यं नास्ति इदम्। एवञ्च इदं सम्प्रदानकारकं तु न। एवञ्च चतुर्थी सम्प्रदानार्थे नास्ति। तर्हि कस्मिन् अर्थे? सामान्यतः तत्र एतादृशम् अस्ति चेत् यदि कारकं न, तर्हि उपपदचतुर्थी इति उच्यते। विभक्तिः द्विविधा, कारकविभक्तिः इत्येका, उपपदविभक्तिः इत्यन्या। कारकाणि आश्रित्य अर्थात् कर्तृसंज्ञां, कर्मसंज्ञां, एवं 6 कारकाणि आश्रित्य विभक्तयः प्रवर्तन्ते। कदाचित् अनाश्रित्यापि विभक्तयः प्रवर्तन्ते। यथा रामेण सह लक्ष्मणः गच्छति इत्युक्ते रामेण तृतीया किमर्थमस्ति? सः इति पदं प्रयुक्तम्, अतः तृतीया वर्तते। एवञ्च एषा तृतीया कारकतृतीया न, अर्थात् करणकारकम् इति कारणेन अथवा कर्तृकारकम् इति कारणेन प्राप्ता तृतीया न, किन्तु उपपदतृतीया इति उच्यते। एवमेव प्रतिपत्तये इत्यत्रापि कारकं न, कारकम् इति कथं ज्ञायते? तत्र अर्थमाश्रित्य एव, क्रियया सह सम्बन्धः कीदृशः इत्याश्रित्य एव कारकमपि निर्णीयते। इदं तु कारकं भवितुं नार्हति। तर्हि कः सम्बन्धः? तत्र उपपदचतुर्थी इति उक्ते अपि कः अर्थः उच्यते? प्रतिपत्त्यर्थं वन्दे, तदर्थम्। एवञ्च क्रियार्था क्रिया, वन्दनक्रिया, नमस्करणक्रिया, वन्दनं नमस्करणं, नमस्करणक्रिया किमर्थम् अस्ति? प्रतिपत्त्यर्थं, वागर्थयोः अवगमनार्थम् अहं नमस्करोमि इति वदन् अस्ति। एवञ्च प्रतिपत्तिक्रियार्थ वन्दनक्रिया अस्ति अत्र। प्रयोजनम् इति वक्तुं शक्यते। प्रतिपत्ति अर्थपदस्य प्रयोजनम् इति अर्थः। प्रतिपत्तिक्रियार्थ तत्र वन्दनक्रिया। अत्र विशेषं पश्यन्तु, सामान्यतः कारकं नाम किं? क्रियान्वयी कारकम् इति वदामः। क्रियया सह यदन्वयति तत् कारकम् इति। अत्र क्रियया सह वस्तुतः अन्वयः अस्ति, अर्थात् क्रियायाः प्रयोजनं तथा प्रतिपत्तिः इति। वन्दनक्रियायाः प्रयोजनं प्रतिपत्तिः, क्रियासम्बन्धः अस्ति।
तथापि इदं कारकं न इत्युच्यते। कारकचतुर्थी इति न परिगण्यते व्याकरणे, किन्तु उपपदचतुर्थी इति स्वीक्रियते। तर्हि कारकं किं भवति? क्रियायाः सिद्धौ यत् उपकरोति, क्रियायाः सम्पादने यत् सः करोति तदेव कारकं भवति। प्रयोजनं कदा? क्रियायाः परिसमाप्तेः परं किञ्चित् प्रयोजनं प्राप्येत। प्रतिपत्तिः इति किञ्चित् प्रयोजनं, बन्धनक्रियायाः परिसमाप्तेः परम् इदं प्रयोजनं प्राप्येत। अतः क्रियासम्बन्धः अस्ति चेदपि इदं कारकं न। क्रियायाः निष्पत्तौ, क्रियायाः निर्वर्तनार्थं यद् अपेक्षितं तत्सर्वं कारकं भवति। कश्चन कर्ता भवति, किमपि उपयुज्य क्रिया क्रियते, तत् करणं भवति, कस्मिंश्चित् देशे क्रिया क्रियते, एवञ्च अधिकरणं भवति, एवञ्च क्रियायाः अभिनिष्पत्तौ अथवा क्रियायाः निर्वर्तने यत् सः करोति तत्सर्वं कारकम् इति परिगण्यते। यत् क्रियया किञ्चित् प्रयोजनं प्राप्यते तत् कारकम् इति न परिगण्यते। अतः एव अत्र कारकचतुर्थी इति न स्वीक्रियते, किन्तु उपपदचतुर्थी इति अत्र सूत्रं तु अस्ति एव, तद्विषये चिन्ता मास्तु, किन्तु अत्र उपपदचतुर्थी इति उच्यते। एवञ्च क्रियामाश्रित्य एव इदं सर्वं निर्णीयते। अतः केवलं पदमस्ति इति किमपि निर्णेतुं न शक्यते। क्रियापदमस्ति, क्रियापदमस्ति इति कारणेन क्रियापदेन सह सम्बन्धः कीदृशः इति आश्रित्य इदं कारकम् उत न, कारकं चेत् का विभक्तिः, कारकं न चेत् का विभक्तिः, क्रियाया सह सम्बन्धः कारकं न चेदपि क्रियाया सह सम्बन्धः कीदृशः इति सर्वं तत्र चर्च्यते। एवम् अन्यत् किमस्ति? जगतः इति पदमस्ति। जगतः इत्यस्य वन्दे इति क्रियया सह कोऽपि सम्बन्धो नास्ति। जगतः पितरौ, पितरौ वन्दे, कस्य पितरौ? जगतः पितरौ। एवञ्च पितरौ इत्यनेन सह सम्बन्धः जगच्छब्दस्य, अतः अपि इदं कारकं न, सम्बन्धार्थे षष्ठी इति उच्यते। किन्तु यत्र यत्र षष्ठी अस्ति सर्वत्र सम्बन्धार्थः भवेदेव इति नास्ति, कारकषष्ठी अपि भवति। उदाहरणार्थं बालकस्य पठनं, बालकस्य पठनं, बालकः पठति, बालकस्य पठनं, बालकः पठति इत्यत्र कर्ता कः? बालकः, पठनक्रियायाः कर्ता। बालकस्य पठनम् इति वाक्येपि कर्ता कः? बालकः एव। पठनक्रियां कः करोति? बालकः एव करोति। कः भेदः अनयोः वाक्ययोः? एकस्मिन् वाक्ये तिङन्तमस्ति, पठति इति तिङन्तप्रयोगः कृतः, अन्यस्मिन् वाक्ये कृदन्तशब्दः प्रयुक्तः, पठनम् इति। तावानेव भेदः। किन्तु बालकः पठति इत्यत्रापि तदेव कर्तृकारकं, बालकस्य पठनम् इति वाक्येपि बालकः एव कर्तृकारकं, किन्तु कर्तृकारकस्य षष्ठीविभक्तिः भवति, बालकस्य पठनम् इत्यत्र। एवं कारकषष्ठी अपि भवितुम् अर्हति, क्रियासम्बन्धमाश्रित्य। पठनक्रियया सह सम्बन्धः अस्ति इति कारणेन बालकस्य पठनम् इति वाक्ये कारकषष्ठी इति उच्यते। किन्तु जगतः पितरौ वन्दे इत्यस्मिन् वाक्ये क्रियया सह सम्बन्धः नास्ति इति कारणेन कारकषष्ठी न, सम्बन्धार्थे षष्ठी इति उच्यते। एवं क्रियासम्बन्धमाश्रित्य सर्वेषां पदानां कः अर्थः इति निर्णयः क्रियते। अतः केवलम् एकं पदमस्य किमपि निर्णयितुं न शक्नुमः। यथा इदानीं साहचर्यम्, एवं बहवः अंशाः अपेक्षिताः, एवं क्रियासम्बन्धोऽपि द्रष्टव्यः, तदाश्रित्य अर्थः निर्णीयते। अन्यत् उदाहरणं अन्यदपि अस्ति, अत्र वागर्थयोः प्रतिपत्तये इति अस्ति। अत्र कस्मिन् अर्थे षष्ठी अस्ति? कोऽपि वदति वा? उट्टङ्क्य सूचयतु। तत्रापि षष्ठी अस्ति। क्रियया सह सम्बन्धः कीदृशः इति चिन्तनीयं सर्वदा।
ततः परं निर्णयः कर्तव्यः। लोकेश महोदयेन सम्बन्धे इति उत्तरं दत्तं। क्रियया सह यदा वयं सम्बन्धः कीदृशः इति यदा चिन्त्यते तदा अंशद्वयम् अस्माभिः अत्र द्रष्टव्यम्। एकं तु वाक्यं चेत् तिङन्तं भवति सामान्यतः, तिङन्तं वाक्यं। यदि तिङन्तं नास्ति चेदपि तिङन्तम् अध्याह्रियते। यदा बालकः गतवान् इत्युक्तेपि अत्र किमपि तिङन्तम् अध्याहृत्य एव वाक्यार्थः क्रियते। सामान्यतः तिङन्तं तु भवति। पुनश्च कृदन्तैः अपि क्रिया बोध्यते। यतः कृत्प्रत्ययाः तिङ्प्रत्ययाश्च धातोः एव भवन्ति। इदानीं वन्दे इति प्रधानक्रिया, तिङन्तक्रिया। प्रतिपत्तिः इत्यपि काचित् क्रिया एव, किन्तु कृदन्तेन बोध्यते। अतः तिन् प्रत्ययः अस्ति। तिन् प्रत्ययः भावार्थे भवति। भावो नाम कः? अतः क्रिया एव, क्रियामेव बोधयति। किञ्च प्रतिपत्तिः इति काचित् क्रिया अस्ति। अतः एव अत्र मया वाक्यं लिखितम्, अहं वागर्थौ प्रतिपद्ये। पृथक् क्रियते चेत् तदा किं भवति? अहं वागर्थौ प्रतिपद्ये, प्रतिपद्यते। अहम् इति अस्ति, अतः प्रतिपद्ये। वागर्थौ इति कस्यां विभक्तौ अस्ति अत्र? प्रथमा विभक्तिशेपि वागर्थौ इत्येव भवति, प्रथमा द्विवचनेपि, द्वितीया द्विवचनेपि वागर्थौ इत्येव भवति। अत्र आम्, द्वितीया इति उक्तं, सप्तमी इत्यपि उक्तं। पुनः क्रियया सह सम्बन्धः कीदृशः इति दृष्ट्वा एव का विभक्तिः इति निर्णयः कर्तव्यः। अहं प्रतिपद्ये, कः अर्थः? अहम् अवगच्छामि। सामान्यतः अर्थः वक्तव्यश्चेत् पद इति अस्ति, गत्यर्थकः, अतः ज्ञानार्थकः भवति। अहम् अवगच्छामि। अहं किम् अवगच्छामि? वागर्थौ अवगच्छामि। एवञ्च इदं कर्तृपदं न, यतः अहम् अवगच्छामि, कर्तृपदम् अहम्। अतः प्रथमा विभक्तिः न। प्रथमा विभक्तिः कस्य? सामान्यतः कर्तृपदस्य। कर्मणि प्रयोगे अन्यत् कर्मणः भवति, कर्तरि प्रयोगे कर्तुः, इदं तु कर्तरि प्रयोगः अस्ति। अतः प्रथमा विभक्त्यन्तं पदम् अन्यदस्ति, कर्तृपदं। वागर्थौ इति कर्तृपदं भवितुं नार्हति। अतिकरणम् अपि सप्तमी इति केनचित् उक्तं। सप्तमी चेदपि सामान्यतः किं भवेत्? द्विवचनं भवेत्। द्विवचनं किं भवति? वागर्थयोः इति भवति। अत्र तु वागर्थौ इति वर्तते। अतः प्रथमादिवचनम् अथवा द्वितीयादिवचनं भवेत्। प्रथमादिवचनं तु भवितुं नार्हति। किम् अहम् अवगच्छामि? वागर्थौ अवगच्छामि। एवञ्च इदं कर्म अस्ति क्रियायाः। लेखनम् अवगच्छामि, विषयम् अवगच्छामि, एवं वागर्थयोः इति लिखितं खलु महोदय, अतः वागर्थयोः इति सप्तमी इति चिन्तितम्। आमां, षष्ठी द्विवचनमपि शक्यते, सप्तमी अपि शक्यते खलु तत्रापि। एवञ्च अहं वागर्थौ प्रतिपद्ये इत्यत्र कर्मकारकं भवितुमर्हति, वागर्थौ इति। प्रतिपद्ये इति तिङन्तमस्ति। यदि प्रतिपद्ये इति निवार्य प्रतिपत्तिः इति कृदन्तपदं प्रयुक्तं चेत् तदा किं भवति? कर्मकारकस्य एव षष्ठी विभक्तिः भवति। कर्मकारकस्य सप्तमी न भवति कदापि। एवञ्च वागर्थयोः इति कस्मिन् अर्थे षष्ठी इति चेत् कर्मकारकस्य षष्ठी। किमर्थं? प्रतिपत्तिः अवगमनक्रियायाः कर्म अस्ति, आधारः न। सप्तमी चेत् आधारः खलु भवेत्। अवगमनस्य आधारः वागर्थौ न, किन्तु अवगमनस्य कर्म। किम् अवगच्छामि? वागर्थौ अवगच्छामि, कर्म अस्ति। अतः कर्मणि षष्ठी वर्तते।
कथं निर्णीतं कर्मणि षष्ठी इति क्रियया सह सम्बन्धः कीदृशः इति आश्रित्य यदा क्रिया इति उच्यते क्रियापि प्रधान संयोगः विप्रयोगः किन्तु वाक्ये सर्वदा तिङन्तबोध्या क्रिया एव भवति इति नास्ति बहूनि कृदन्तानि अपि भवितुम् अर्हन्ति अतः कृदन्तपदेनापि सम्बन्धो भवितुम् अर्हति तिङन्त प्रधानक्रियाया भवति तिङन्तबोध्याया क्रिया भवति तेन सह अपि सम्बन्धः भवितुम् अर्हति एवञ्च कया क्रियया सम्बन्धः वर्तते इति आश्रित्य अत्रापि अत्र अर्थः कः कर्मणि षष्ठी अस्ति उत सम्बन्धार्थे षष्ठी अस्ति यतः कर्मणि षष्ठी चेत् अर्थः अन्यः सम्बन्धार्थे षष्ठी चेत् अर्थः अन्यः एवञ्च कः अर्थः इति निर्णेतव्यः भवति इदं सर्वं कथं निर्णीयते इति चेत् प्राधान्येन क्रियासम्बन्धम् आश्रित्य निर्णयः क्रियते एवञ्च पदान्तरेण विशेषेण क्रियया सह सम्बन्धम् आश्रित्य निर्णयः क्रियते तो अन्यत् उदाहरणं स्वीकुर्मः इदं सुलभमेकम् उदाहरणं मया स्वीकृतम् एवञ्च इतोपि स्पष्टं भवति इत्यतः अत्र सर्वाणि कारकाणि सन्ति ददाति इति क्रियापदं वर्तते कः करोति ददाति महेशः ददाति एवञ्च क्रियायाः कर्ता सः किं ददाति धनं ददाति केन हस्तेन ददाति तत् करणं धनं कस्मै गच्छति बालकाय गच्छति अतः तत् सम्प्रदानं धनं पूर्वं कुत्र आसीत् प्रदानात् प्राक् कोशे आसीत् कोशात् पृथक् भूय दीयते पूर्वं कोशे आसीत् पृथक् क्रियते ततः परं दीयते अतः कोशः अपादानकारकं भवति यतः पृथक् क्रियते तत् अपादानं एषा क्रिया कुत्र भवति गृहे भवति दानं कुत्र करोति गृहे स्थित्वा करोति अतः इदम् अधिकरणम् एवञ्च क्रियायाः सिद्ध्यर्थं क्रियायाः निर्वर्तनार्थं किं किं केन क्रमेण सहकरोति इत्याश्रित्य किं कारकम् इति निर्णयः क्रियते अत्र यशसः प्राप्त्यर्थम् इति मया लिखितं तत् कारकं न यद्यपि क्रियासम्बन्धः अस्ति क्रियायाः फलं तत् यशसः प्राप्तिः इति तथापि क्रियासम्बन्धः अस्ति इति कारणेन सर्वं कारकम् इति न उच्यते क्रियायाः सिद्ध्यर्थं यत् सः करोति तत् कारकं भवति क्रियायाः फलं कारकं न अतः क्रियायाः फलं चेत् तदा चतुर्थी विभक्तिः प्रयुज्यते अथवा एवं प्राप्त्यर्थम् इति प्रयोगः क्रियते अथवा तुमुन् प्रयुज्यते प्राप्तुं ददाति एवं फलं चेत् तदा कश्चन क्रमः अस्ति कथं प्रयोगः कर्तव्यः इति कारकं चेत् कश्चन क्रमः अस्ति एवमेव अर्थनिर्णये अपि वाक्ये का विभक्तिः अस्ति क्रियया सह सम्बन्धः कीदृशः इति आश्रित्य तस्य कः अर्थः इति निर्णयः क्रियते अन्तिमम् एकम् उदाहरणं स्वीकुर्मः अग्रिमः श्लोकः रघुवंशस्यैव क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितीर्षुः दुस्तरं मोहात् उडुपेनास्मि सागरम् अत्र त्रीणि वाक्यानि भवितुमर्हन्ति क्व सूर्यप्रभवः वंशः क्व अस्ति इति किमपि वक्तव्यं क्व च अल्पविषया मतिः अहं दुस्तरं सागरं मोहात् उडुपेन तितीर्षुः अस्मि प्रथमतः अत्र अर्थस्य निर्णयविषये चिन्तयामः इदानीं प्रभवः इति पदं वर्तते प्रभवः इति पदस्य सामान्यतः कः अर्थः अत्र भूधातुः अस्ति भवति इत्यर्थे भूधातुः कश्चन कृत्प्रत्ययः वर्तते ऊकारान्तः धातुः अतः अप् इति कश्चन प्रत्ययः भवति अतः भवः इति रूपं सिद्ध्यति अयं प्रत्ययः कस्मिन् अर्थे भवति भावार्थे भवति भावो नाम का भावः नाम कः क्रिया यथा पठनं लेखनं पठनम् इत्यस्य कः अर्थः पठनक्रिया इत्यर्थः लेखनम् इत्यस्य लेखनक्रिया इत्यर्थः एवं प्रभवः इत्यस्य उत्पत्तिक्रिया एव प्रभवः इति पदेन उच्यते किन्तु अयं प्रसिद्धः अर्थः यदि स्वीक्रियते तर्हि अन्यैः पदैः सह सम्बन्धः भवितुं नार्हति
किमर्थम्? इदानीं सूर्यप्रभवः वंशः इति अस्ति। यदि प्रभवः इत्यस्य उत्पत्तिः इति अर्थः उच्यते चेत् इदानीं सूर्यप्रभवः सूर्यस्य उत्पत्तिः इति वक्तव्यम्, अथवा सूर्यस्य उत्पत्तिः वंशः इति यदि वदामः, वंशात् सूर्यस्य उत्पत्तिः न जाता, किन्तु सूर्यात् उत्पन्नः कश्चन वंशः अस्ति, सूर्यवंशः इति कश्चन वर्तते, सूर्यात् उत्पन्नः इति उच्यते। किन्तु सूर्यः एव न उत्पन्नः वंशात्, सूर्यात् कश्चन वंशः उत्पन्नः। अतः यदि प्रभवः इत्यस्य सामान्यतः व्युत्पत्त्या प्राप्यः यः अर्थः अस्ति, प्रसिद्धः अर्थः, सः अर्थः भावार्थः यदि स्वीक्रियते प्रत्ययस्य, तर्हि अन्यैः पदैः सह सम्बन्धः भवितुं नार्हति। सम्बन्धः किमर्थं न भवति? काचित् कथा अस्ति, सूर्यवंशस्य विषये काचित् कथा अस्ति, सूर्यस्य स्थानं किम् इति काचित् कथा अस्ति, अतः तेन सह सम्बन्धः न भवति। अतः किं कर्तव्यं भवति? अन्यः कोऽपि अर्थः वक्तव्यः। एवञ्च व्याकरणं सहकरोति अर्थनिर्णये, किन्तु केवलं व्याकरणमाश्रित्य अर्थनिर्णयः न भवति। यतः इदानीं प्रभवः इत्यस्यैव व्याकरणमाश्रित्य एव अर्थद्वयं वक्तुं शक्यते, भावार्थे प्रत्ययः इत्यपि वक्तुं शक्यते, अथवा तत्र अन्येषु कारकेषु अपि भवितुमर्हति इत्यपि सूत्रमस्ति। भावार्थे एकम्, अन्यानि कारकाणि अपि बोधयितुं शक्नोति अयं प्रत्ययः इति अस्ति। किं कारकं बोधयितुं शक्नोति इति सूत्रेण न उच्यते। कः अर्थः युज्यते इति दृष्ट्वा अस्माभिः निर्णयः कर्तव्यः, अत्र इदं कारकम् अपेक्षितम् इति। इदानीं प्रभवः इत्यत्र किं कारकं युज्यते? सूर्यस्य वंशस्य च सम्बन्धः कीदृशः? सूर्यवंशः इति अस्ति, अर्थात् सूर्यात् उत्पन्नः अयं वंशः इति प्रसिद्धिः वर्तते। सूर्यात् उत्पन्नः वंशो नाम सूर्यः किं भवितुमर्हति? अपादानकारकं भवितुमर्हति। अयं वंशः सूर्यात् उत्पन्नः, अपादानकारकं भवितुमर्हति, अन्यानि कारकाणि भवितुं नार्हन्ति। एवञ्च प्रभवः इति पदस्यापि अर्थः कथं कर्तव्यः? कारकत्वेन अपादानार्थः यथा प्राप्येत तथा व्युत्पत्तिः अत्र प्रदर्शनीया भवति। किं कर्तव्यं? प्रभवति अस्मात् इति प्रभवः, इदानीम् अपादानकारकम् आगतं, प्रभवति अस्मात् इति प्रभवः, यस्मात् उत्पद्यते सः प्रभवः। किमर्थम् अयम् अर्थः स्वीकृतः? अन्यैः पदैः सह, या सूर्यवंशस्य कथा या अस्ति, अत्र यानि पदानि वर्तन्ते तैः सह सम्बन्धो न भवति। अतः सिद्धमपि अर्थं, भावार्थं परित्यज्य अस्माभिः किं क्रियते? अपादानार्थः स्वीक्रियते। अपादानकारकम्, अपादनव्युत्पत्तिः अत्र प्रदर्श्यते। प्रभवति अस्मात् इति प्रभवः, सूर्यः प्रभवः यस्य सः सूर्यप्रभवः इति बहुव्रीः। इदानीं सूर्यप्रभवः वंशः इति अन्वयः भवितुम् अर्हति। सूर्यः उत्पत्तिस्थानं यस्य वंशस्य, सः वंशः सूर्यप्रभवः वंशः। तो एवं क्वच अल्पविषयामतिः इति भवतु। अहं दुस्तरं सागरं मोहान् रूपेण तितीर्षुः अस्मि इति अस्ति। अत्रापि सागरम् इति पदस्य, सागरः, सागरस्य अपत्यं सागरः भवितुमर्हति। सागरपदस्यापि बहवः अर्थाः भवितुमर्हन्ति, किन्तु अत्र कथम् अर्थः निर्णीयते? दुस्तरम् इति अस्ति, उडुपेन इति पदमस्ति, अतः समुद्रः इति अर्थः निर्णीयते सागरपदस्य। उडुपपदस्यापि अर्थाः वर्तन्ते। तत्र उडुपो नाम चन्द्रः इति अर्थः अस्ति। उडुपः इत्यस्य प्लवः, यत् उपयुज्य तत्र प्लवनं, नद्यां प्लवनं शक्यते, सोऽपि उडुपः इति पदेन व्यवह्रियते। अत्र कः अर्थः इति कथं निर्णीयते? सागरम् इति पदमस्ति। चन्द्रः चेत् सागरपदेन सम्बन्धे क्लेशः भवति।
अतः प्लवः इति यदि अर्थः स्वीक्रियते तर्हि सागरपदेन अर्थः सम्बन्धः वक्तुं शक्यते। अतः तदाश्रित्य व्युत्पत्तिरपि निर्णीयते। उडुप इति अस्ति चेदपि उडु इति पदस्यापि बहवः अर्थाः सन्ति पुनः, किन्तु उडुपपदस्य कः अर्थः इति आश्रित्य व्युत्पत्तिः कथं वक्तव्या इति निर्णयः क्रियते। उडु इत्यस्य जलम् इत्यर्थः। उडुनि जले पाति रक्षति इति उडुपः। जले निमज्जनं यथा न भवेत् तथा यत् रक्षति सः उडुपः भवति। चन्द्रः इत्यर्थे एवं व्युत्पत्तिः न उच्यते, तदा उडु इत्यस्य नक्षत्रम् इति अर्थम् आश्रित्य अन्यथा व्युत्पत्तिः प्रदर्श्यते। एवञ्च प्रथमम् उडुपपदस्य नाम व्याकरणेन द्विधापि व्युत्पत्तिः भवितुमर्हति, किन्तु अर्थः कथं निर्णीयते? प्रथमं वाक्यार्थः कः इति आश्रित्य सागरमिति पदमस्ति, दुस्तरं सागरमिति वर्तते। एवञ्च सागरपदस्य कः अर्थः इति निर्णयः क्रियते। तेन पदेन सम्बन्धः उडुपपदस्य यदि इष्टः तर्हि उडुपपदस्य कः अर्थः भवितुमर्हति इति निर्णयः क्रियते। तदाश्रित्य व्युत्पत्तिः कथं वक्तव्या व्याकरणेन? उडुनि पाति, उडुनि इत्यस्य जलमित्यर्थः, तस्मिन् पाति इति यदि व्युत्पत्तिरुच्यते तर्हि अन्यैः पदैः सह सम्बन्धः भवितुमर्हति। अतः तत्र उडुनि पाति इति अर्थं स्वीकृत्य उडुपो नाम प्लवः, सागरम् अहं प्लवेन तितीर्षुः अस्मि इति वाक्यस्य अर्थः निर्णीयते। पुनः अत्र किं वक्तव्यम्? अत्र विभक्तिः का इति निर्णेतव्यं। विभक्तिः निर्णेतव्या चेत् क्रियया सह सम्बन्धः कीदृशः इति वक्तव्यम्। अस्मिन् पश्यन्तु, अत्र तिङन्तक्रिया का अस्ति? अस्मि इति अस्ति। अहमस्मि। अस्य कर्मपदं किमपि नास्ति। अस्मि इति क्रियायाः कर्म अपि नास्ति, किमपि नास्ति, नाम अन्यानि कारकाणि न सन्ति एव। कस्याः क्रियायाः कारकाणि वर्तन्ते? तरणक्रियायाः सन्ति कारकाणि। प्रधानक्रिया यद्यपि अस्मिन् वाक्ये अस्मि इति अस्ति, अस्मि इति पदेन सम्बद्धं कारकम् एकमेव, कर्तृकारकम्, अहमस्मि, तावदेव। अस्मि इत्यस्य अहं कीदृशः? अहं तितीर्षुः। तितीर्षुः इत्यस्य कः अर्थः? यः तरितुम् इच्छति सः तितीर्षुः। तरणक्रिया काचिदस्ति अत्र। तरणक्रियायाः कर्म सागरम्। किं तितीर्षुः अस्मि? सागरं तितीर्षुः अस्मि। कस्य तरणं कर्तुम् इच्छामि? सागरस्य। एवञ्च तरणक्रियायाः कर्मपदमस्ति, न तु अस्मि इत्यस्य। अतः कया क्रियया पदं सम्बद्धमस्ति इति अस्माभिः अवलोकनीयं भवति। तरणक्रियायाः कर्म, तरणक्रियायाः करणं किम्? उडुपेन। उडुपेन तितीर्षुः तृतीया विभक्तिः। अत्र करणं भवितुमर्हति, यतः तत् साधनं, तदुपयुज्य करणं क्रियते। अतः करणकारकं भवितुमर्हति। करणकारकम् इत्यतः तृतीया। कस्य करणमिदं? तरणक्रियायाः करणं। पुनश्च मोहात् तितीर्षुः अस्मि इति उक्तं। मोहात् इति पञ्चमी विभक्तिः प्रयुक्ता। पञ्चम्याः कः अर्थः? अपादानकारकं चेदपि पञ्चमी भवति। गृहात् बालकः आगच्छति, अपादानकारकं। किन्तु अत्र अपादानकारकं भवितुं नार्हति। किमर्थं? तत्र कर्मपदमेव नास्ति किमपि। कर्म सागरम् इति अस्ति, किन्तु सागरं मोहात् तस्मात् पृथक् भवति इति वक्तुं न शक्यते। समुद्रः, सागरः मोहात् पृथक् भवति इति वक्तुं न शक्यते, किन्तु मोहः एव कारणं। तरणं कर्तव्यम् इत्यत्र उडुपेन तरणं कर्तव्यम् इत्यत्र कारणं मोहः। नेक्स्ट कन्वोकेशन् आगतಲ್ಲ ಅವಾಗ ಬರಬಹುದು. अतः किं वक्तव्यं भवति? इदं कारकं न, किन्तु उपपदविभक्तिरस्ति। अत्र हेत्वर्थे पञ्चमी वर्तते। सामान्यतः हेत्वर्थे तृतीया प्रयुज्यते, किन्तु अत्र हेत्वर्थे पञ्चमी प्रयुक्ता। मोहात्, मोहकारणेन
अहं किं कर्तुम् इच्छामि सागरम् उडुपेन तितीर्षुः तो एवं तत्र क्रियासम्बन्धः कीदृशः अन्यैः पदैः सह सम्बन्धः कीदृशः इति आश्रित्य अर्थस्य निर्णयः क्रियते इति अयं कश्चन क्रमः व्याकरणपरम्परायां कोऽपि प्रश्नः अस्ति पृच्छन्तु अग्रे श्वः अनुवर्तयिष्यामः आचार्यः उडुपः इत्यस्य अर्थः कः इति पुनः उच्यताम्। उडुपः नाम प्लवः नौका इव लघ्वी तत्र रौण्ड् भवति खलु किम् आङ्ग्लभाषायां किं पदमस्ति न स्मर्यते यत् रौण्ड् भवति राफ्ट् इव रौण्ड् शेप् तद् उडुपः इति उच्यते कैनो किन्तु उडुपः इत्यस्य चन्द्रः इत्यपि अर्थः अस्ति अत्र अयम् अर्थः युज्यते सागरम् इति पदमस्ति अतः अत्र प्लवः इति अर्थः प्लवते प्लवः इति अर्थः युज्यते अतः सः अर्थः स्वीक्रियते तदाश्रित्य व्युत्पत्तिरुच्यते पाति जले रक्षति पाति इति श्लोक अर्थः शब्देन विना तिष्ठति वा इति चेत् न तिष्ठति अतः शब्दार्थयोः सम्बन्धः नित्यः इति खलु पूर्वं चर्चितं शब्द अर्थयोः सम्बन्धः नित्यः किन्तु अर्थाः बहवः भवितुमर्हन्ति कः अर्थः इति अतः एव उक्तं यद्यपि शब्दस्य अर्थः वर्तते किन्तु निर्णयः कथं क्रियते इति चेत् तत्र वाक्यं पुनः एकवारं पठित्वा समापयितुं शक्यते पृथगर्थनिविष्टानां पृथगर्थानुपातिनाम् इन्द्रियाणां यथाकायं मृते देहान्न कल्पते तथा पदानां सर्वेषां पृथगर्थनिवेशिनां यद्यपि सर्वेषां पृथक् अर्थाः वर्तन्ते वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते यदि वाक्यम् इति किञ्चित् नास्ति तर्हि तत्र कः अर्थः इति निर्णयितुं न शक्यते तेन यदि पदानि प्रयोक्तुं शक्यते तेन किमपि ज्ञानं न भवति अतः किमपि ज्ञातव्यं चेत् वाक्यमपेक्षितम् करणसाधनम् एव हरि ओम् आचार्यः आचार्य एकः प्रश्नः फलुप्रश्नः कथं प्रष्टव्यम् इति न जाने इदानीं रामार्जुनयोर्युद्धम् इत्यादिषु स्थानेषु मुख्यः अर्थः यदि स्वीक्रियते तर्हि तात्पर्यानुपपत्तिः तर्हि अत्रापि तात्पर्यानुपत्तिरूपं किञ्चित् कारणं वर्तते तर्हि लक्षणायाः अस्याश्च भेदो वा किम् अत्र किमपि तत्रापि तात्पर्यानुपपत्तिः इति किञ्चित् स्वीकुर्मः लक्षणबीजम् इति उच्यते खलु अर्थात् इदानीम् अयं तु श्लोकः प्रवृत्तः यत्र शक्त्या अर्थाः कथ्यन्ते तत्रैव किल आमाम् इदानीं सत्यं तत्र लक्षणः नास्ति एतेषु वाक्येषु प्रधानार्थः एव तत्रापि कः अर्थः स्वीकर्तव्यः इति प्रश्ने एतानि सहकुर्वन्ति तर्हि याः इमाः सामग्र्यः तात्पर्यानुपपत्तवेव अङ्गीक्रियन्ते कस्मादस्य लक्षणव्यवहारो नास्ति नाम मुख्यार्थत्यागः नास्ति खलु प्रसिद्धस्य अर्थस्य कस्यचित् तु त्यागं कुर्मः आम् किन्तु त्यागेपि लक्षणा नाम का यदि मुख्यार्थत्यागः क्रियते नाम साक्षात् प्राप्यमाणः यः अर्थः शब्देन सः अर्थः यदि परित्यज्यते तत् सम्बद्धः कश्चन अर्थः स्वीक्रियते तदा लक्षणः इदानीम् एकस्य एव प्रसिद्धार्थाः एव बहवः सन्ति चेत् तत्र कश्चन अर्थः निर्णीयते चेत् सः लक्षणः न भवति वाच्यार्थः एव वाच्यार्थेषु कश्चन स्वीक्रियते तर्हि वाच्यार्थबाधे सति तात्पर्यानुपपत्तिः लक्षणाबीजम् इति धरणीधराचार्यः किमपि सन्ति वा नाम शक्यार्थः स्थितः भवति लक्षणायाः प्रवृत्तिः परन्तु अत्र तथा न शक्यार्थ एव यदि अनेके भवन्ति चेत्
अतः अत्र लक्षणायाः अवसरः एव नास्ति। अर्थात् तात्पर्यं यद् इष्टं तन्नोपपद्यमानमस्ति तदा एव एताः सामग्र्यः इदानीम् उपयुज्यन्ते इति कृत्वा तावदेव तात्पर्यात् इति केवलम् आश्रित्य एव केवलं पृष्टं। तात्पर्यं तु लक्षणायाः विषये भवति। लक्षणायाः विषये नाम तात्पर्यानुपपत्तितः लक्षणायाः प्रवेशः तु तथा नास्ति। तर्हि यथा हरिं सेवते इति चेत् हरिशब्दस्य अर्थः कपिरपि भवति। तर्हि सेवते इति पदम् अनुरुध्य अस्माभिः हरिशब्दार्थः निर्णेतव्यः भवति। शक्यार्थाः यत्र सन्ति तात्पर्यस्य आश्रयणम् अवश्यं कार्यम् इति नियमः नास्ति। तदर्थमेव एतादृशे तत्र सम्प्रयोगः विप्रयोगः इत्यादि तत्र गणना कृता किल आचार्यैः तिलकाचार्यैः। अतः अनयोः प्रभेदः ईषत् तु अवगन्तव्यः भवति इति मे मतिः। अवगम्यते किल? तात्पर्यम् इत्यस्य कः अर्थः इत्यपि निर्णेतव्यं। नाम तात्पर्यमिति पदेन किम् इष्टं तत्र इति। लक्षानुपपत्तेः लक्षणायाः बीजं तात्पर्यानुपपत्तिः इति उच्यते खलु। तात्पर्यमिति पदेन किम् इष्टं तत्र। अत्र सर्वत्र तात्पर्यानुपपत्तिः इति वक्तुं न शक्येत तदा। अन्वयानुपपत्तिः इति अस्ति किल, औचिति इति अस्ति। आम् आम्। नाम वाक्यपदीयस्य अयम् अभिप्रायः किञ्चित् विस्तृतरूपेण यथा शब्दार्थबोधः अस्माकं भवेत् इति किञ्चित् विस्तृतरूपेण सामग्री विवरणं तु तैः दत्तं तावदेव। एवञ्च प्रायः नाम यत्र वाक्यार्थे स्वीकृते अन्वयः न उपपद्यते। सिद्धः श्लोकः शक्तिग्रहं व्याकरणोपमान कोशाब्दवाक्यव्यवहारतश्च इति अस्ति किल। अतः तादृशानि सामग्र्यादीनि अत्र न कल्प्यन्ते इति भर्तृहरेः तात्पर्यं नास्ति। एतैः यथा अस्माकं सारल्यं भवेत् तथा एव उपायाः विशदीकृताः तावदेव। आचार्य एकः प्रश्नः। बालकस्य पठनमिति उदाहरणं दत्त्वा तत्र श्रूयते वा? इदानीं वदतु। आम्, बालकस्य पठनमिति भवान् उदाहरणं दत्तवान्। तत्र भवान् उक्तवान् यत् बालकः कर्ता अस्ति। अत्र एवं वक्तुं शक्यते वा यत् बालकः कर्ता नास्ति किन्तु अत्र उपपदविभक्तिः वर्तते षष्ठी शेषे इति वक्तुं शक्यते वा? आमां शक्यते। नाम विवक्षाम् आश्रित्य यदि अत्र कारकं न इष्टं सम्बन्धः एव अभिप्रेतस्ति तदा भवन्ति इति अस्ति किल। आमां तत्र सौकर्यं सौविध्यं भवति। आमां अतः सम्बन्धार्थे षष्ठी इत्यपि अस्तु, धन्यवादः। एवमेव उदाहरणार्थं मातरं स्मरति इत्यत्रापि मातुः स्मरति इति प्रयोगः दर्शितः। सम्बन्धार्थे षष्ठी कर्मकारकस्यापि अप्रयोगः तथापि भवितुमर्हति। मातुः स्मरति इति अत्र मातुः इति कारकं नास्ति वा?
नास्ति मातृसम्बन्धि स्मरणम् इत्यर्थे सम्बन्धार्थे षष्ठी एवं कथं ज्ञायते? इति अस्ति किल दोग्धिपयः इति कथनेन न दोषाय भवति। उपादानादीनि कारकाणि अविवक्षितानि यदा भवन्ति तदानीमेव विवक्षा वर्तते। आचार्याणां तु विवक्षा नास्ति, येषां विवक्षा नास्ति तेषां कृते तद् द्विकर्म, अस्माकं कृते तथा नास्ति। अतः स च धातुः द्विकर्मकधातुः नास्ति इति वक्तुं न शक्यते। तदपि अत एव तत्र तेषां व्याकरणपरिपाटी एवमस्ति, विवक्षातः कारकाणि भवन्ति इति ते कथयन्ति। विवक्षा वक्तुः विवक्षा, न तु श्रोतुः विवक्षा। यद्यपि स्पष्टीकर्तव्यं किल, तदर्थम्। आमाम्, अन्यथा अन्यः एव अर्थः उच्येत तत्र। अस्तु, तर्हि आचार्य मम संशयः अत्र यत् यदि कोऽपि वदति मातुः स्मरति, तर्हि वयं कथं जानीमः यत् तेन सम्बन्धरूपेण षष्ठी प्रयुक्ता अथवा अत्र तु सुलभं। मातुः स्मरति इत्यत्र तु क्लेशः एव नास्ति, द्वितीया भक्तिः न प्रयुक्ता। बालकस्य पठनम् इत्यत्र क्लेशः स्यात्, यतः कर्मकारकं चेदपि षष्ठी एव, सम्बन्धार्थेपि षष्ठी एव। अतः तत्र कः अर्थः युज्यते सम्यक्तया इति दृष्ट्वा अर्थस्य निर्णयः क्रियते। उदाहरणं अग्रिमशः स्तरपाठे दर्शयिष्यामि। उदाहरणार्थं ब्रह्मजिज्ञासा इत्यत्र शङ्कराचार्यैः चर्चा क्रियते। ब्रह्मणः जिज्ञासा, अत्र कस्मिन् अर्थे षष्ठी, सम्बन्धार्थे षष्ठी उत कर्मणि षष्ठी इति अर्थभेदः भवति तेन कारणेन। अतः तैः तत्र ब्रह्मजिज्ञासा इति पदविषये चर्चा कृता। एवं कः अर्थः युज्यते इति दृष्ट्वा तत्र अर्थः अस्माभिः निर्णेतव्यः भवति। एवं तर्हि बालकस्य पठनम् इत्यत्रापि समस्या वर्तते खलु, यतोहि यदि कर्म न प्रयुक्तं तर्हि, यदि कर्मस्य इच्छा अस्ति तर्हि तु बालकः पठति इति किमर्थं न प्रयुक्तं पूर्वमेव? इदानीं बालकस्य पठनं पश्य इति वक्तव्यमस्ति मया। अन्यदेकं क्रियापदं वक्तव्यं तस्य कर्म भवेत् इदम्। यदि प्रथमाय भक्तौ चेत् एवं प्रयोक्तुं न शक्यते। बालकः पठति, भवान् पश्यतु इति वाक्यद्वयं प्रयोक्तव्यम्। एकेन वाक्येन वक्तव्यं चेत् तदा बालकस्य पठनं पश्य इत्येव वक्तव्यं भवति। तदा तु कृदन्तं पदम् आनेतव्यं। कृदन्तं पदम् आनीतं चेत् कर्मणः षष्ठी भवति। अतः एतादृश अवसरे अपेक्षितं भवति। अस्तु, धन्यवादः। तदा तु तत्र यथा इदानीं बहवः अंशाः सन्ति, एतान् अंशान् आश्रित्य तत्र कः अर्थः युज्यते इति दृष्ट्वा सः अर्थः निर्णेतव्यः। किञ्च तदा सम्बद्धविषयाणामपि ज्ञानम् अपेक्षितं भवति। रविः आम्, समापयतु। हस्तं गमयत। अस्मि आचार्य। एतावत्पर्यन्तं एतावत्पर्यन्तं तिलकाचार्याः शब्दार्थ स्मृतिहेतून् सुलभतया निरूपितवन्तः। अतः तेभ्यः धन्यवादान् व्याहरामि। श्वः कार्यशालायाः अन्तिमं दिनं वर्तते। 6 वादने आरम्भः। सर्वे वयं समये समुपस्थिताः भवेम। मङ्गलं कृत्वा अस्याः समापनं कुर्मः।
वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः धन्यवादाः।